हरि ओम। ओम यं मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः भारतस्य कोणानुकोणेषु समागताः अत्र व्यासमण्डपे समाहुताः समागताः संयुक्ताः संस्कृतप्रेमिणः अद्य अस्माकं व्यासश्री ज्ञानगंगा व्याख्यानमालायाः चतुर्विंशति अधिक द्विशततमं व्याख्यानं तृतीय पर्यायस्य चतुर्विंशतितमं व्याख्यानं। यतोहि भारतीय ज्ञान परंपरा मुररिकृते इदानीं शतव्याख्यानानाम् आयोजनं भविष्यति, तत्र कदाचित् काश्चित् संभावनाः अपि अत्र पर्यालोचयिष्यन्ते। अस्मिन् क्रमे अद्य अस्माभिः सह संयुक्ताः सन्ति युव काव्य रचयितॄणां मार्गदर्शकाः। निकट अतीते मोदी महोदयानां चरितम् उररीकृत्य प्रायशः सहस्रात्मक श्लोकानां रचयितारः अपि च वंशी विनोद प्रभृति काव्यानां रचयितारः अस्माकं कनिष्ठ भ्रातरः आचार्य डॉक्टर सोमनाथ दास महोदयाः आहुताः सन्ति। प्राच्य छन्दोमयी तथा अर्वाचीन घटना सम्बलिता रचना कथं स्यात् तत्र आचार्याणां प्रवृत्तिः सर्वैः श्लाघ्यन्ते एव। अद्य केन उपायेन नवीन काव्य रचना भवेत्, कथं नवीन काव्यानि संस्कृतस्य कृते उपादेयानि भविष्यन्ति, तत्र सामाजिक तथ्यं केन उपायेन एव वयं स्थापयिष्यामः। अस्मिन् क्रमे प्राचीन परंपरा या अस्ति काव्य कारणं तदपि अत्र पर्यालोचयिष्यन्ते। अस्तु तर्हि भवन्तः जानन्ति अस्माकं ये सभापतयः सन्ति महामहिमशालिनः सर्वशास्त्र विशारदाः वस्यवाणी कवयः आचार्य हरिकृष्ण सत्पथि महोदयाः अपि च अस्माकं स्वागतार्थम् अपरेपि कवयः अस्माकं सर्वेषां गुरवः काव्यशास्त्रधुरिणः आचार्य प्रमोद चंद्र मिश्रवर्याः, वरिष्ठाः शाब्दिकाः आचार्यः प्रशांत कुमार भला महोदयाः, इमे सर्वे अत्र उपस्थिताः। अद्य तु मणिपुरतः बहवः विद्वांसः अत्र संयुक्ताः सन्ति। आचार्य रंजित महोदयः, हृदयंगम शर्मा महोदय, उपेन्द्र महोदयः पश्यामि। अस्ति तर्हि इदानीं कार्यक्रमस्य प्रारम्भं करिष्यामः। शाब्दिकाः प्रशांत कुमार महला महोदयाः एव रायगढ़ विश्वविद्यालयस्य परिचालनं करिष्यन्ति। दुर्गादास महोदयः शृङ्गेरी प्रदेशात् समागताः सन्ति, किन्तु अस्माकं कर्मणः निर्विघ्नं कामयिष्यन्ति वैदिकमङ्गलवाक्येन। आचार्य उमाकांत पंडा महोदय धन्यवादं व्याहरिष्यन्ति।
तर्हि इदानीं मनोरुन्धे दुर्गाशरणरथ महोदयः एव मङ्गलवाक्येन कार्यक्रममिदं प्रारम्भयन्तु इति दुर्गाशरणं। श्री गुरुभ्यो नमः। हरिः ओम्। या ते धामानि परमाणि यावमाया मध्यमा विश्वकर्मन्नुते मा शिक्षा सखिभ्यो हविषस्वधावः स्वयं याजस्वतन्वं प्रधानः वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्याहुवेम स नो विश्वानि हवनानि जोषद्विश्वसम्भूरवसे साधुकर्मा विश्वकर्मन् हविषा वावृधानः स्वयं योजस्व पृथिवीमुतद्याम् मुह्यन्त्वन्ये अभितः सपत्ना इहास्माकं मघवा सूरिरस्तु चक्षुषः पिता मनसा हि धीरो घृतमेने अजनन्नं न माने यदेदन्ता अदद्रहन्त पूर्व आदिद्या वा पृथिवी अप्रथेताम् यो नः पिता जनिता यो विधाता धामाः निवेद भुवनानि विश्वा यो देवानान्नामधा एक एव तग्गो भुवनायन्त्यन्या। हरिः ओम्। ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अभिमन्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतमातुः योग्यपुत्रेषु अन्यतमाः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः येषाम् अनुप्रेरणया अयं कार्यक्रमः प्रचलति, येषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति, ते भवन्ति अस्माकं गुरवः। अस्य कार्यक्रमस्य सभापतयः आचार्यः हरेकृष्ण सत्पथी महोदयः। कार्यक्रमस्य प्रारम्भे आचार्यचरणानां चरणकमले नतिततिः विनिवेदयामि। पुनश्च अपरे ये भवन्ति अस्माकं समेषां गुरवः कविकोकिलाः विद्युत्तल्लजाः नैकेषु शास्त्रेषु कृतभूरि परिश्रमाः अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः, ये प्रतिरविवासरम् अत्र उपस्थितानां समेषां कविता माध्यमेन स्वागतं कुर्वन्ति। तेषां कार्यक्रमस्य प्रारम्भे अहम् अत्र स्वागतं करोमि, तेषां चरणकमलयोः प्रणतिततिः विनिवेदयामि। पुनश्च अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः, तेषां विषये भवन्तः सर्वे जानन्ति। वस्तुतः ते भवन्ति छात्रवत्सलाः, छात्राणां कृते दत्तप्राणाः, छात्राणां कथम् उपकारः भविष्यति इति एतदर्थं ते सदैव यतमानाः सन्ति। यत्र कुत्रापि निवसन्तु नाम तत्र प्रतिरविवासरं यथा समयं यथा कार्यक्रमस्य प्रारम्भः भवेत् तदर्थं ते सदैव यतन्ते। इति हेतोः तेषां समन्वयकमहोदयानाम् अस्य कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि। पुनश्च अस्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं प्रतिरविवासरं शृङ्गेरी प्रदेशतः ये वेदध्वनिं कुर्वन्ति ते भवन्ति अस्माकम् अनुजकल्पाः दुर्गाशरणरथ महोदयाः। तेषामपि अत्र अहं स्वागतं करोमि। महदिदं सौभाग्यम् अद्य अस्माकम् आमन्त्रणं स्वीकृत्य अस्माभिः सह ये आधारपुरुषरूपेण संयोजिताः सन्ति ते भवन्ति तिरुपतौ अवस्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य वरिष्ठाः आचार्याः एसोसिएट प्रोफेसर डॉक्टर सोमनाथ दास महोदयाः। तेषां विषये भवन्तः इतः पूर्वं श्रुतवन्तः, अस्माकं समन्वयक महोदयाः उपस्थापितवन्तः। ते भवन्ति
युवानः विद्वांसः कविता रचना विषये येषाम् अबाधा गतिः वर्तते। तत्र नरेन्द्र दामोदर मोदी अस्माकं ये भवन्ति प्रधानमन्त्रिणः तेषां जीवनम् आधारीकृत्य ते काव्यं रचितवन्तः। न केवलं काव्यं, तेषां गवेषणा विषये अपि गभीरं ज्ञानं वर्तते इति हेतोः तेषाम् आधारपुरुषाणाम् अत्र कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि। तेषाम् अद्य आलोच्य विषयः वर्तते नवीन काव्यरचना प्रवृत्तिः। नवीनान् विषयान् आधारीकृत्य कथं काव्यरचनं भवेत् अस्मिन् विषये ते अद्य उपस्थापयिष्यन्ति। मन्ये अद्य ये अत्र अस्माकं शोधछात्राः सर्वे मार्गनिर्देशकाः अत्र संयोजिताः सन्ति तेषाम् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। तर्हि वयम् इदानीं प्रकृतम् अनुसरामः। मन्ये अद्य अत्र अस्माकम् आचार्यः प्रमोदचन्द्र मिश्र महोदयः उपस्थिताः न सन्ति इति हेतोः वयं साक्षात् विषयं प्रविशामः। इदानीम् अहम् अनुरुन्धे अस्माकम् आधारपुरुषान् डॉक्टर सोमनाथ दास महोदयान् भवन्तः कृपया भवतां विषयम् उपस्थापयन्तु इति। आचार्यः। साक्षात् मया एव आरम्भः करणीयः। भवन्तः प्रारम्भयन्तु। मध्ये अस्माकम् आचार्याः यदा आगमिष्यन्ति तेषां कृते अवसरः कल्पयिष्यति। अद्य जादवपुर विश्वविद्यालयस्य अस्माकं मित्रवर्याः अशोक कुमार महतो महोदयः अपि अस्माभिः सह संयुक्ताः सन्ति। अस्तु। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। ओम नमो भगवते वासुदेवाय। शरदिन्दु सुन्दर रुचिश्चेतसि सामे गिरां देवी अपहृत्य तमः सन्ततम् अर्थान् अखिलान् प्रकाशयतु। सभायै नमः। कार्यक्रमस्यास्य ये अध्यक्षाः भवन्ति आचार्याः गुरवः मम मार्गदर्शकाः तेषां सर्वेषां कृते मम प्रणतिततिं विनिवेदयामि। ज्येष्ठभ्रातरः बुद्धेश्वर षडङ्गी महोदयाः तेभ्यः मम प्रणतिततिं विनिवेदयामि। प्रशान्तकुमार महला महाभागाः ज्येष्ठभ्रातरः सन्ति तेभ्यः मम प्रणतिततिं निवेदयामि। अन्ये ये अत्र श्रोतारः सन्ति सर्वेपि विद्वत्तल्लजाः कविपुङ्गवाः नवरचना दक्षाः पटवः विद्वांसः तेभ्यः सर्वेभ्यः पुनः पुनः प्रणतिततिं विनिवेद्य आधुनिक भारते आधुनिक युगे काव्यरचना प्रवृत्तौ नवीनाः आचाराः नवाचाराः के सन्ति, कथम् अस्माभिः तत्र प्रवृत्तिः अस्माकं भवेदिति किञ्चित् अत्र परिशीलयामः। भवन्तः सर्वे जानन्त्येव काव्यानि इदानीं केन मार्गेण गच्छन्ति, काव्यानि कथम् इदानीं रच्यन्ते। सर्वत्र नवाचाराः दृश्यन्ते। तत्र कविः यत् काव्यं लिखति कवेः यः अभिप्रायः भवति, काव्यस्य यः अभिप्रायः भवति, सः अभिप्रायः सहृदयस्य हृदयस्पर्शः इति अत्र उच्यते। येन मार्गेण अस्माभिः काव्यं लिख्यते येन केनापि मार्गेण भवतु, यदि अस्माकं कविता सहृदय हृदयं स्पृशति, हृदयस्य
नेत्राभ्याम् अश्रूणि निस्सारयितुम् अस्माकं काव्यानि शक्नुवन्ति तर्हि काव्यस्य काव्यत्वं सफलं भवति इति मामकिनः अभिप्रायः। तत्र इदानीं काव्यरचना क्षेत्रे बहवः नवाचाराः दृश्यन्ते। वस्तुतः रचनायाः अयमारम्भः इदानीन्तनकाले नास्ति। अप्राचीनकालात् कवितारचना धारा प्रवाहिता वर्तते। वैदिकमहर्षयः वैदिकमन्त्रान् कवित्वरूपेण कवित्वसंस्कार बीजभूत प्रतिभाद्वारा एव ते रचितवन्तः। सर्वेपि मन्त्राः तत्र गद्यरूपेण भवतु अथवा पद्यरूपेण भवतु तैः दृष्टाः आविष्कृताः पुनः मौखिकपरम्परया अग्रे सारिताः। यदा वेदाः रचिताः तदा सप्त छन्दसां तत्र प्रयोगः तत्र दृश्यते। तेषां सर्वेषामपि छन्दसाम् उपछन्दांशी अपि भवन्ति। तत्र विभागाः अपि दृश्यन्ते। अतः गायत्री, उष्णिक्, त्रिष्टुप्, जगति, पंक्ति, बृहति इत्यादि सप्त छन्दसां प्रयोगं कृत्वा वैदिककाले मन्त्राः रचिताः आसन्। तत्र गद्यभागः अपि प्राप्यते स्म यजुर्वेदे। यजुर्वेदः गद्यमयी रचना भवति इति अस्माभिः ज्ञायते। पुनश्च संगीतमयी रचना सामवेदरूपेण रचिता। संगीतधारा तत्र प्रसृता दृश्यते। तत्र सप्त तत्र स्वराः भवन्ति, यथा सारी गामा पाधा नी इति। तत्र षड्जस्वरः, ऋषभस्वरः, गान्धारस्वरः, मध्यमस्वरः, पंचमस्वरः, धैवतस्वरः, निषादस्वरः इति सप्तस्वराणाम् आधारेण तत्र गीतमयी रचना सामवेदरूपेण प्रादुर्भूता। ये देवताः तत्र आहूताः तेषां स्वागतार्थं तेषां मनोरञ्जनार्थं यज्ञवेदिकायाम् अत्र एतादृश सामगान पद्धतिः प्रारब्धा आसीत्। एवमेव तत्र छन्दोमयी रचना ऋग्वेदस्य पद्येषु मन्त्रेषु दृश्यते। गद्यमयी रचना अथर्ववेद तत्र यजुर्वेदस्य मन्त्रेषु दृश्यते। एवं च गीतमयी रचना सामवेदस्य मन्त्रेषु दृश्यते। एषा भवति प्राचीनकाल रचना परंपरा। ततः परं यदा कदाचित् उच्यते श्रुत्युक्तस्तु कृते धर्मः त्रेतायां स्मृति संभवः द्वापरेषु पुराणोक्तः कलौ आगम संभवः इति। एतानि शास्त्राणि तत्र प्रतियुगं रचितानि आसन्। यदा कृतयुगम् आसीत्, सत्ययुगम् इति अस्माभिः उच्यते, तत्र वेदानां प्रादुर्भावः आसीत्। वेदानां रचना तस्मिन् समये कृता आसीत्। कदाचित् वेदाः दृष्टाः इति उच्यन्ते। वेदानां तत्र प्रासंगिकता आसीत्। तत्र ये मन्त्राः आसन् तेषां धारा त्रिविधा धारा इति धाराधारेण तत्र त्रयी इति वेदानां प्रासंगिकता। वेदानां कृते त्रयी इति पदस्य उपयोगः क्रियते। यतः अत्र त्रिधा रचनाधारा दृश्यते। गद्यमयी रचना, पद्यमयी रचना, पुनश्च गीतिमयी रचना। यदा स्मृतियुगम् आगतं तदानीं सूत्ररूपेण बहूनि तथ्यानि तत्त्वानि तत्र रचितानि अभवन्। तत्र श्रौतसूत्रं, शुल्बसूत्रं, स्मार्तसूत्रम् इति एवं प्रकारेण सूत्रयुगस्य समये तत्र रचनाधारा श्रुतिमूलिका आसीत्। श्रुतिरूपेण एव रचना तत्र रचनाः कृताः अदृश्यन्त। तत्र कदाचित् व्याकरणस्य सूत्राणि, कदाचित् निरुक्तस्य सूत्राणि, एवमेव अन्येषां धर्मसूत्राणाम् एवं च श्रौतसूत्राणां, स्मार्तसूत्राणां रचना एकस्मिन् पर्याये अभूत्। उपनिषदां रचना कदाचित् श्लोकरूपेण तत्र छन्दोभिः तत्र अक्रियत। तत्र गद्यभागः अपि दृश्यते। तदनन्तरं परंपरा अग्रे सारिता। यदा स्मृतियुगम् आगतं त्रेतायुगे नाट्यशास्त्रस्य प्रादुर्भावः जातः। नाट्यशास्त्रं भरतमुनिना तत्र रचितं। तत्र अतीव सुलभतया कदाचित् रामायणस्य रचना अपि तत्र त्रेतायुगे वाल्मीकि महर्षिणा कृता। तत्रापि कीदृशी रचनाधारा अस्माभिः ज्ञातुं शक्यते। तत्र छन्दोमयी रचना तत्र दृश्यते। अनुष्टुभा एव वाल्मीकिना अनेके श्लोकाः तत्र रामायणे तत्र रचिताः। एवमेव पुराणेष्वपि
तथा प्रभावः दृश्यते। केषुचित् पुराणेषु गद्यभागः अपि वर्तते, केषुचित् पुराणेषु पद्यभागः अस्ति। छन्दसां बहूनां प्रयोगः तत्र तत्र दृश्यते। तत्र अस्माकं प्राचीन परम्परायां यानि छन्दांसि वर्तन्ते तेषां सर्वेषामपि छन्दसां प्रयोगं कृत्वा अग्रे अग्रे तत्र रचनाः प्रसृताः प्रवृत्ताश्च। तत्र तत्र अभिज्ञानसमये कालिदासस्य साहित्यं पश्यतु, अन्येषां कवीनां साहित्यं पश्यतु, सर्वेषां साहित्ये छन्दोमयी रचना प्राप्यते। कुत्रचित् गद्यमयी रचना, कुत्रचित् चम्पू रचना, अर्थात गद्य पद्य उभयात्मिका रचना तत्र तत्र प्राप्यते। एषा प्रवृत्तिः तत्र अस्माकं प्राचीन प्रवृत्तिः अस्ति। एतदर्थं किमर्थम् एतत् सर्वं कृतं? किमर्थं गद्यमयी रचना वा पद्यमयी रचना तत्र तत्र अलङ्काराणां रसस्य गुणस्य पुनश्च रीतेः पाकस्य संज्ञायाः प्रयोगं कृत्वा तत्र प्राचीन प्रणाल्या एतादृशाः श्लोकाः किमर्थं रचिताः? किमर्थं काव्यं रचितं? किमर्थम् एतादृशी प्रवृत्तिः आसीत्? अत्र केवलम् एकमेव कारणं प्रवृत्तेः अस्याः भवति सौन्दर्य सम्पादनम्। भवन्तः अत्र जानन्तु सर्वे, किमपि वस्तु यदि सौन्दर्य सम्पादन पूर्वकं जनानां पुरस्तात् उपस्थाप्यते तर्हि तद्वस्तु प्रति जनानाम् आकर्षणम् अधिकं भवति। जनाः तं प्रति आकृष्टाः भवन्ति यदि तत्र सौन्दर्यं भवति। किमपि वस्तु भवतु, किमपि प्रोडक्शन भवतु, किमपि द्रव्यं भवतु, किमपि तथा पदार्थः कोऽपि भवतु, किमपि भवतु, यदि सौन्दर्यपूर्णरीत्या तस्य उपस्थापना क्रियते तर्हि तद् वस्तु प्रति जनानाम् आकर्षणम् अधिकाधिकतया भवति। एतदर्थम् एव तत्र अलङ्कारशास्त्रस्य प्रादुर्भावः जातः। अलङ्कारशास्त्रे अस्माकं काव्यरचना प्रवृत्तीनां विषये महदुल्लेखः अस्ति। तत्र तत्र काव्यस्य स्वरूपं कथं भवेत्, काव्ये कानि कानि तत्त्वानि भवेयुः, काव्यस्य सौन्दरीकरणं कथम् अस्माभिः कर्तुं शक्यते, तत्र रमणीयता कथम् आपादयितुं शक्यते इति एतत् सर्वं चिन्त्यं भवति। यदि तादृशी रमणीयता काव्येषु न भवति, अस्माकं काव्यरचना प्रवृत्तौ यदि सौन्दर्य सम्पादनात्मिका बुद्धिः नास्ति तर्हि तत् काव्यं केनापि आदृतं न भवति। अतः सौन्दर्य सम्पादनार्थम् एव अलङ्कारशास्त्रस्य प्रादुर्भावः जातः। तत्र विधीनाम् उल्लेखः कृतः अस्ति। तेन विधिना काव्यानां रचना यदि क्रियते तर्हि जनानाम् आकर्षणं चित्ताकर्षणम् अस्माभिः कर्तुं शक्यते। अत्र उच्यते यानेव शब्दान् वयम् आलपामः, यानेव चार्थान् वयम् उल्लिखामः, तानेव विन्यास विशेष भव्यैः संलापयन्तो कवयो जयन्ति। ये शब्दाः सामान्य रूपेण लोके व्यवह्रियन्ते, ये अर्थाः सामान्य रूपेण बुद्धौ स्फुरन्ति सामान्य जनानाम्, अभिधेयार्थ रूपेण बुद्धौ स्फुरन्ति, तानेव शब्दान् अर्थान् च विशेष रूपेण तत्र विन्यस्तान् कृत्वा कवयः विजयिनः भवन्ति। तत्र उच्यते ये यशस्विनः भवन्ति कवयः, येषां जरामरणजं भयं नास्ति जीवने, तादृशाः रससिद्धाः कवीश्वराः सर्वदा विजयिनः भवन्ति इति तत्र उच्यते भर्तृहरिणा। एवमेव समयाधारेण मानवस्य मनसि तादृशाः केचन भावाः आगच्छन्ति। ये भावाः शब्दैः रूपान्तरिताः जायन्ते, मानसमन्थनं भवति, ब्रेन स्टॉर्मिंग इति उच्यते, चिन्तनमन्थनं भवति। तेन मन्थनेन तस्य हृदयात् काव्यधारा निस्सरति। समयाधारेण तत्र तत्र काव्यधारासु परिवर्तनमपि दृश्यते। यथा जुगं तथा तेषां रचनाधारा परिवर्तिता अवलोक्यते। यदा सः चिन्तयति तदा तदन्तर्निहित कलाशक्तेः परिप्रकाशः जायते। तस्य मनसः रूपम् एकस्य शिल्पिनः रूपम् इव प्रतिभाति। वञ्चित, लाञ्छित, अवहेलित, अपाङ्क्तेय मानवानां कृते सः चिन्तयति। नवाचाराः काव्ये ये भवन्ति तत्र तत्र कदाचित् समयः आसीत्, एकस्मिन् समये प्रकृतेः विषये एव जनाः चिन्तनं कृतवन्तः, प्रकृतेः विषये एव लिखितवन्तः। कदाचित् जलस्य वर्णना, कदाचित् पृथिव्याः वर्णना, कदाचित् सूर्यस्य वर्णना, कदाचित् मरुतः वर्णना,
कदाचित् उषा देव्याः वर्णना, कदाचित् तत्र पशुपक्षीणां वर्णना, कदाचित् सरित् समुद्राणां वर्णना, कदाचित् वृक्षलता पादपानां वर्णना, कदाचित् हिमालयस्य वर्णना, कदाचित् गंगानद्याः वर्णना इति एवं प्रकृति परकम् आसीत् तेषां मानसं। ते ऋषयः तत्र तत्र वैदिक देवतानाम् आह्वानार्थं स्तुत्यर्थं तदा मन्त्रान् रचितवन्तः। परन्तु कालक्रमेण यदा यदा समाजे परिवर्तनं दृश्यते, यदा यदा समाजे परिवर्तनानि जायन्ते, तत्र तत्र समाजे समस्याः प्रादुर्भूयन्ते। समस्याधारेण समस्यानां निराकरणार्थं तदा तदा साहित्येपि परिवर्तनं भवति। साहित्यं तत्र परिवर्तते। तदा कदाचित् वैदिकमन्त्राणाम् अर्थबोधः सामान्यजनानां कृते कर्तुं न शक्यते, तत्र अर्थबोधः न भवति तेषां। तदर्थं स्मृतिशास्त्राणां रचना जाता, तदर्थं पुराणानां रचना जाता। सरल उपायेन सरलछन्दोभिः सरलपद्यावलीभिः तत्र रचना प्रवृत्तिः अवलोक्यते। जनाः सरलतया तेषां सर्वेषामपि वैदिकसिद्धान्तानां ज्ञानं प्राप्तुं शक्नुवन्ति। ये तत्र वेदेषु तत्र प्रौढशब्दावलीभिः तत्र संरचिताः संगुम्फिताः वर्तन्ते। पौराणिकशास्त्रेषु तु अतीव सरलतया तेव इति उच्यते। इतिहासपुराणाभ्यां वेदं समुपबृंहयेत् इति अत्र उच्यते। अतः इतिहासे पुराणे च ये विषयाः सन्ति ते सर्वेपि विषयाः तेषां जनानां कृते तात्कालिक सामाजिक परिस्थितेः कृते, तात्कालिक सामाजिक मानवानां कृते निर्मिता तत्र रचना जाता आसीत्, येन साधारणजनाः, स्त्रीजनाः, शूद्रजनाः येषाम् अधिकारः वेदेषु नासीत् तेषां कृते एतादृशी रचना प्रवृत्तिः आगता, प्रादुर्भूता च। कालक्रमेण पुनः पुनः साहित्यस्य प्रादुर्भावः जातः। तत्र तत्र वैदिक उपाख्यानानि स्वीकृत्य, पौराणिक उपाख्यानानि स्वीकृत्य, तत्र तत्र उपजीव्य काव्यानि स्वीकृत्य, उपजीव्य काव्यम् इत्युक्ते रामायणं, महाभारतं, श्रीमद्भागवतम् आधारीकृत्य, अपि च अन्यानि पुराणानि आधारीकृत्य पुराणेषु याः ऐतिहासिक घटनाः, यानि चरित्राणि, विशिष्टानि चरित्राणि आसन्, तेषां सर्वेषामपि चरित्राणि आधारीकृत्य काव्यरचना प्रवृत्तिः जाता। तत्र तत्र काव्यानि लिखितानि रचितानि च। तदनन्तरं यदा समयस्य अग्रगतिः, अग्रे तत्र समयः धावति, समयाधारेण परिवर्तनं जायते समाजे पुनः पुनः। यदा तत्र तत्र प्रतिराज्यं प्रतिराष्ट्रं किमपि परिवर्तनं भवति, राष्ट्रे समस्याः दृश्यन्ते, ताः समस्याः आधारीकृत्य जनजागरणार्थं, जनसचेतनार्थं, पुनश्च सामाजिक परिवर्तनार्थं समाजस्य दर्पणरूपेण पुनः पुनः साहित्यस्य सर्जना क्रियते। सर्जनायां प्रवृत्तिः अवलोक्यते कवीनां। तत्र तत्र तथैव प्रवृत्तिः अस्माभिः चिन्तनीया अस्ति। कदाचित् आङ्ग्लशासकाः अस्माकं भारतं प्रति आगताः, अस्माकं सर्वेषां देशवासीनां पीडनं कृतवन्तः। तेषाम् इतः निष्कासनार्थम् अनेके क्रान्तदर्शिनः कवयः तत्र प्रादुर्भूताः। भारतीय तत्र राजनैतिक परम्परायां शान्तिम् आनेतुं, भारतीय समाजे शान्तिम् आनेतुं तत्र तत्र कविताः रचितवन्तः। पुनश्च आङ्ग्लानाम् इतः निष्कासनार्थं तत्र रक्तस्य औष्णीकरणार्थं तादृश कवितानां रचनां ते कृतवन्तः। एवं भवति वञ्चित, लाञ्छित, अवहेलित, अपाङ्क्तय मानवानां कृते कवेः चिन्तनं, कवेः काव्यसर्जना प्रवृत्तिः, काव्यसृष्टि प्रवृत्तिः। कदाचित् सः मानवानाम् अश्रूणि दृष्ट्वा स्वयं क्रन्दति, अश्रूणि तेषां मोचयितुं तत्र चिन्तयति कवितामाध्यमेन। कदाचित् विप्लवस्य सेनापतित्वं निर्वहति, कदाचित् तस्य मनसि परिस्फुरति प्रेम्नि विप्लवः, विप्लवस्य प्रेम च। तदनुप्राणनायां सह रचयति काव्यं। साधारण सत्यमपि कविसुलभ छद्मा वर्णतले अलुक्कायिता न भवति। कदाचित् अप्रकाशित समग्र प्रवञ्चनायां विद्यमानायाम् अपि तद्भवति प्रकाशितम्। तदा भवति काव्यपुरुषस्य विजय यात्रा। तदा काव्यप्रवृत्तिः विजयं प्राप्नोति। कदाचित् आनन्द निरानन्दयोः छायालोकः कविचक्षुषी मायाञ्जनस्य लेपनं करोति। कदाचित् प्रणयस्य प्रतिदानत्वेन प्रतारणां लब्ध्वा तस्य लेखनी वेदनायाः चित्रणं कर्तुं प्रवर्तते। कदाचित् वास्तवजीवनस्य विषम जात्रापथे क्षताक्तः सन् भाव विह्वलित भाषया सुन्दर रूपायनं करोति काव्यस्य। कदाचित् जातीयतायाः मोहनमन्त्रेण दीक्षितः सन् देशप्रीतिपरकं काव्यं सृजति। कदाचित् किशोर प्राणस्य मनस्तात्विक चिन्ताधारा कवेः अन्तः
मुग्धतां परिपूरयति विह्वलयति च तां प्रवर्तयति च कवितां रचयितुं तस्यां विह्वलावस्थायां तस्य मानसमार्गे कवित्वस्य आद्य पदध्वनिः श्रूयते प्रतिभा साधना आद्य अभ्यासानां त्रिवेणी संगमात् संभवति तस्य सृष्टिः यतः उच्यते काव्यप्रकाशे मम्मटाचार्येण काव्यस्य कारणं किं काव्य प्रवर्तनायां किं कारणं भवति के तत्र काव्यं कर्तुं प्रवर्तन्ते येषां सविधे त्रिवेणी संगमः अस्ति कस्य केषां केषाम् इत्युक्ते अत्र उच्यते प्रतिभा व्युत्पत्तिः अभ्यासः शक्तिर्निपुणता लोकशास्त्र काव्याद्यवेक्षणात् काव्यज्ञ शिक्षया अभ्यासः इति हेतुस्तदुद्भवे तस्य उद्भवे तस्य प्रवृत्तौ प्रवर्तनायाम् अत्र त्रीणि कारणानि भवन्ति दण्डचक्र न्यायेन तत्र न व्यस्ताः अपि तु समस्ताः एते विषयाः भवन्ति एतेन एव ते काव्यरचनायां प्रवृत्ताः भवन्ति काव्यं रचयितुं समर्थाश्च जायन्ते अत्र उच्यते शक्तिः नाम काव्यत्व बीज रूप संस्कार विशेषः तत्र संस्कारः यस्य समीपे भवति सः एव काव्यं रचयितुं समर्थः भवति पुनश्च शक्तिः निपुणता कथं भवति लोकशास्त्र काव्याद्यवेक्षणात् लोकं पश्यति समाजं पश्यति समाजे काः घटनाः जायन्ते समाजे काः समस्याः वर्तन्ते तासां समस्यानां निराकरणार्थम् एव तत्र सः प्रयत्नं करोति काव्यं रचयितुं प्रवर्तते तत्र लोकस्य अवेक्षणं करोति पुनश्च शास्त्राणाम् अवेक्षणं करोति शास्त्राणि पठति शास्त्राणि अस्माकं कृते मार्गदर्शनं कुर्वन्ति अस्माकं जीवनस्य कृते जीविकायाः कृते शास्त्रेषु ये विषयाः प्रौढाः तत्र अबुद्धाः विषयाः येषां बोधः सामान्यजनैः कर्तुं न शक्यते तेषां प्रतिबोधनार्थं सरल सुन्दर सावलील ललित कान्त कोमल पदावलीनां चयनं कृत्वा कविः काव्यं रचयति छन्दोभिः भवतु अथवा छन्दोविहीन पद्यैः भवतु तानि सर्वाण्यपि तत्त्वानि एकत्रीकृत्य सरल सावलील भाषया तत्र रचयति काव्यं सः कविः समाजस्य कृते सामाजिकानां कृते तत्र सरल हृदयानां कृते ये तु सामान्य जनाः भवन्ति सुकुमारमतयः भवन्ति तेषां कृते तत्र उच्यते चतुर्वर्ग फलास्वादः अल्पधियामपि सुखाय तादृश काव्यरचना प्रवृत्तिः कवीनां दृश्यते एवं प्रकारेण सः त्रिवेणी संगम मध्ये स्नानं कृत्वा त्रिवेणी संगमात् अभ्यास प्रतिभा साधना अभ्यास द्वारा रचयति काव्यं प्रवर्तते काव्यरचनायां स एव कविः नील नभो मंडले जिज्ञासु पक्षिसम काव्यरचनायाः आशाबन्धं धृत्वा अटति इतस्ततः उत्कल साहित्यस्य प्रसिद्ध कविः राधामोहन गणनायक महोदयाः लिखन्ति स्वकवित्व उपलब्धि वासना संदर्भे प्रवृत्ति संदर्भे काव्य माध्यमेन कथं सः लिखति पश्यतु कवि हेबा पाई वासना मोहर प्रबल भारी रे प्रबल भारी नील आकाशर पक्षीटी सम उड़ी बुलुथाए एमोरो मन दुनिया पारी रे दरिया पारी यदा काव्ये प्रवृत्तिः भवति काव्य रचनार्थं कविः प्रवर्तते तत्र प्रयत्नं करोति तदा कथं तस्य मनः कुत्र कुत्र धावति किं पश्यति अत्र कविः वदति कवि हेबा पाई वासना मोहरो प्रबल भारी रे प्रबल भारी नील आकाशर पक्षीटी सम उड़ी बुलुथाए एमोरो मन दुनिया पारी रे दरिया पारी इतः तत्र अस्माकं भारतात् अमेरिका देशं प्रति गच्छति कदाचित् तत्र महासागर नद्याः सकाशात् महासागरं प्रति गच्छति कदाचित् प्रशान्त महासागरात् अटलांटिक महासागरं प्रति गच्छति अतः उड़ी बुलुथाए एमोरो मन दुनिया पारी रे दरिया पारी उल्लास भरे विभरुथाए विदूर देशर विधुर बाए नीलिम नभर निश्चिम पथे द्यू लोक भरा आलोक स्रोते लीला चंचल मेघ महले वज्र बिजुली बरसा तले शैल राजिर छैल देहे कुंज वनर सबुज तोहे पुनश्च नगर पुरीर सौध चूले पल्ली गाँर सरित कूले जंत्र पुरीर बाष्प धूमे क्षुब्ध शोणित युद्ध भूमे तरुच्छाई हिन मरुराइजे केते काहिजे काहारी सहित आलाप करे काहारी सहित मेलाप करे काहार सहित प्रलाप करे काहार सहित विलाप करे उड़ी बुलुथाए इच्छाचारी वन मालतीर भगन प्रीति चातकर पूजा लगन तिथि मरु मूलकर नगन भीति जल प्रपातर उच्छुला गान कुषाण कुलर जीवन व्यथा नारी हृदयर गोपन कथा
ବାର ବନିତାର ଜୀବନ ଜାଳା, ବାଳ ବିଧବାର ସାଧନା ଧାରା, सबु पतितर मथित प्राण, सबुरी लुहर सबुरी लहु, अंतरे आणी करई महु। किं करोति कविः यदा प्रवर्तते कविता रचनार्थम्, एतत् सर्वं करोति तस्य मनः। अत्र कवेः मनः निस्सीम नील आकाशे स्वाधीन विहंगम इव भ्रमणशीलं भवति। तद्देशात् देशान्तरं प्रति गच्छति, सागरात् सागरान्तरं प्रति परिभ्रमति। नील नभस्य निस्सीम पथे द्युलोकस्य आलोक स्रोतसि, लीला चंचल मेघालोके शैलराजेः चित्र पटल समूहे, कुंजवनस्य हरित दृश्ये, नगरस्य सौध चूडेषु, ग्राम्य तटिन्याः तीरदेशेषु, यंत्रपूर्याः बाष्पधूमेषु, छायाहीन मरुस्थाने च सर्वत्र परिक्रमते। मधुलुब्ध मधुकर इव कविः कुसुम वक्षसि स्थितस्य रसस्यास्वादनं कर्तुं प्रयतते। सः न केवलं पुष्पेभ्यः अपि तु चन्द्रस्य ज्योत्स्नायाः, कोकिलस्य मृदुकर्णान्तिक स्वनेभ्यः, गानरत जलप्रपातेभ्यः अपि रसास्वादनं कर्तुं प्रयतते। ततः स्वकवितायाः शब्दावलिं चिनोति। एवं भावधारायाम् अवगाहमानः कविः यदा तस्य चिन्तां शब्दस्य रूपं दातुमिच्छति, तदा तस्य सरस्वती प्रीता सति कथयति, सरस्वती पूजा तेन विधीयते। तत्र उच्यते वाग्देवी एव भवति काव्य रचना मूलभूता देवी भवति। यदा एतादृश्याः सरस्वत्याः चिन्तनं सः करोति, तदा सरस्वती वदति, वत्स मम भक्त मम त्वया न विस्मृतोऽस्म्यहं, प्रीतोऽस्मि सेवायां तव, या वीणा परिवाहिता मया यद्यतुभ्यं, यतः योग्योऽस्ति भवान् नित्वैतत् वादय मधुरस्वनेन, मुग्धं भवतु निखिलं जगत् तव तेन वीणा झंकारेण। एवं प्रकारेण यदा सः काव्यं रचयितुं प्रवर्तते, तदा तत्र प्रवृत्तिः कथं भवति। अत्र काव्य रचना प्रवृत्त्यर्थं के अपेक्षिताः विषयाः अत्र भवन्ति। आधुनिक युगे भवतु अथवा प्राचीन काव्य रचना प्रवृत्तिः भवतु, आधुनिक काव्य रचना प्रवृत्तिः भवतु, कदा तादृशी प्रवृत्तिः तत्र जागर्ति। अत्र कविहृदयस्य अन्तःस्थलात् कवितायाः स्फुरणं कदा भवति इत्यस्मिन् प्रसंगे मया केचन अंशाः अत्र उल्लिख्यन्ते। यथा उच्यते कवितायाः स्फुरणं कदा, यथा यदा दुःखजालबन्धः, कवितायाः स्फुरणं कदा यदा शुभ्र चंद्र ज्योत्स्ना, कवितायाः स्फुरणं कदा वियोग वेदना, यदा कवितायाः स्फुरणं कदा निर्जने भ्रमणं, यदा काव्य प्रवर्तनार्थं काव्य रचनार्थं निर्जने एकान्ते भ्रमणम् अपेक्षते। कवितायाः स्फुरणं कदा यदा गुरुदेव भक्तिः, कवितायाः स्फुरणं कदा यदा मनसः बन्धनं भवति, मनसो बन्धनं यदा, कवितायाः स्फुरणं कदा बुद्धश्च स्वच्छता, यदा कवितायाः स्फुरणं कदा भावे तल्लीनता, यदा कवितायाः स्फुरणं कदा अभ्यासः शिक्षया, यदा कवितायाः स्फुरणं कदा अभ्यासः शिक्षया, यदा कवितायाः स्फुरणं कदा पंडितैः संगतिर्यदा, कवितायाः स्फुरणं कदा विश्वासः आत्मनो, यदा कवितायाः स्फुरणं कदा प्रेम्णश्च प्रभावो, यदा न स्फुरिता कविता तदा कार्येषु व्यस्तता, यदा कवितायाः स्फुरणं कदा चिन्तने दक्षता, यदा कवितायाः स्फुरणं कदा तूलायां प्रौढत्वं, यदा कवितायाः स्फुरणं कदा वाग्देव्याः प्रसादो, यदा कवितायाः स्फुरणं कदा समाजात पीडनं, यदा यदा समाजात पीडिताः भवन्ति केचन मानवाः, तदा तेषाम् अन्तःस्वरः बहिः आगच्छति। अस्माकं भक्त तत्र दासिया बावरी प्रमुखानां कविता अस्माकं उत्कलराज्ये प्रसिद्धाः वर्तन्ते। तत्र पुनः तत्र मुस्लिम कश्चन कविः वर्तते, सः यदा जगन्नाथं द्रष्टुं गतवान्, तस्य निष्कासनं मन्दिरात् कृतवन्तः। बहिः एव स्थित्वा सः भक्त सालवेगः जगन्नाथम् आधारीकृत्य अनेकानि काव्यानि रचितवान्। तत्र भक्ति भाव विह्वलित कविताः सर्वेषां हृदयं तत्र आकर्षन्ति। तादृशाः कविताः भक्त सालवेगेन याः कविताः रचिताः, भक्त सालवेगेन ओडिया भाषया अनेकाः कविताः रचिताः, तेन संस्कृत भाषया अपि काव्यानि रचितानि जगन्नाथम् आधारीकृत्य। हे प्रभु जगन्नाथ, इदानीम् अहम् एतादृश्याम् अवस्थायाम् अस्मि, मम रक्षणं भवन्तः कुर्वन्तु इति तस्य मानसात् तादृशाः कविताः तत्र उद्धृताः जाताः। तादृशी भवति प्रवृत्तिः
तस्य यदा समाजात् पीडनं भवति कवेः तदा सः कवितां लिखति। कवितायाः स्फुरणं कदा प्रकृतौ एकाग्रता यदा वयं सागरं सम्यक् पश्यामः, वयं पर्वतं सम्यक् पश्यामः, वयं समुद्रं सम्यक् पश्यामः, वयं आकाशं सम्यक् पश्यामः, वयं पुष्पं सम्यक् पश्यामः, वयं उद्यानं सम्यक् पश्यामः, वयं तत्र तत्र भ्रमरान् सम्यक् पश्यामः, पशवः पक्षिणः आकाशे पक्षिणः डयन्ते तान् पक्षिणः सम्यक् पश्यामः, तत्र तत्र जन्तवः वनेषु सन्ति, हिंस्राः भवन्तु अथवा गृहपालिताः भवन्तु तान् सम्यक् पश्यामः, तदन्तर्निहित भावान् सम्यक् जानीमः, तदा एव वयं काव्यानि रचयितुं शक्नुमः। तत्र तत्र एकाग्रता अपेक्षते प्रकृतौ। प्रकृतिं प्रति यदि एकाग्र भावना अस्माकं जागर्ति तर्हि वयं कवितां लेखितुं प्रवृत्ताः, प्रकृतिं रचयितुं शक्नुमः इति अत्र उच्यते। कवितायाः स्फुरणं कदा प्राक्तनः संस्कारः यदा संस्कारः अपेक्षते, कदाचित् पूर्वजन्मनः संस्कारः भवति, कदाचित् इह जन्मनि अस्माभिः पुनः पुनः अभ्यासद्वारा निपुणतां सम्प्राप्य तादृशं संस्कारं प्राप्तुं शक्नुमः, येन काव्यानि रचयितुं प्रभवामः, काव्ये प्रवृत्ताः भवामः। एवं कवितायाः स्फुरणं कदा पटुत्वम् ईक्षणे यदा सम्यक् रूपेण ईक्षणं पर्यवेक्षणं प्रतिक्षणं कृत्वा अस्माभिः काव्यानि रचयितुं तत्र शक्यन्ते। एवं प्रकारेण भवति काव्यरचना प्रवृत्तौ केचन ज्ञातव्याः विषयाः। अस्माकं प्राचीनाः ये कवयः आसन् ते सर्वेपि एतेषु निपुणाः आसन्, तेषां प्रवृत्तिः तथैव एतान् विषयान् ज्ञात्वा एव आसीत्। इदानीमपि ये कवयः रचयन्ति तथैव एतेषां प्रवृत्तिः एतेषु विषयेषु अभिज्ञता एव काव्यरचनार्थं प्रवर्तयति। एवमेव तत्र प्राचीन कवयः भवन्तु अथवा आधुनिक कवयः भवन्तु, तेषां भावः एकः, तेषां चिन्तनम् एकं, तेषां प्रवृत्तिः एका भवति। तत्र तत्र प्राचीनकाले यथा कवयः समाजस्य कृते प्रकृतिं दृष्ट्वा एतेषु सर्वेषु अभिज्ञाः सन्तः काव्यानि रचयितुं प्रवृत्ताः आसन्, इदानीमपि कवयः तथैव कुर्वन्ति, तत्र तत्र प्रवृत्ताः इमे भवन्ति। तत्र नास्ति कोऽपि भेदः, सर्वेपि सौन्दर्यम् आपादयितुं शक्नुवन्ति, यतः सौन्दर्यमूलक काव्यानि एव हृदयानि तत्र आकर्षन्ति। तत्र तत्र रमणीयार्थ प्रतिपादक शब्दाः एव तत्र तत्र भवन्ति काव्येषु, यतः सौन्दर्य बोधक तत्त्वानि एव हृदयम् आवर्जयन्ति, हृदयम् आकर्षन्ति इति कारणात्। एवं प्रवर्तनं भवति चेत् सौन्दर्य सम्पादन रूपक प्रवृत्तिः एव अस्माभिः तत्र चिन्त्यते। प्रवर्तनं नाम सौन्दर्य सम्पादनम् एव, काव्येषु प्रवृत्तिः नाम सौन्दर्य सम्पादनम् एव भवति। तत्र तत्र प्रतिभाद्वारा अभ्यासद्वारा निपुणतां सम्पाद्य प्रतिभार्जन पूर्वकं काव्यं यदा रचयितुं वयं प्रवृत्ताः भवामः, तदा तादृश सुन्दर अतीव रमणीय लोभनीय काव्यानि तत्र निस्सरन्ति, येन सर्वेपि सहृदयाः आकृष्टाः भवन्ति। तत्र उच्यते सहृदयाः अस्माकं टार्गेट ऑडियन्स भवन्ति। टार्गेट ऑडियन्स विषये सर्वदा इदानीमपि अस्माकं भारतीय केन्द्र सर्वकार पक्षतः सर्वकार पक्षतः इदानीं नव शिक्षानीतौ टार्गेट ऑडियन्स इति सर्वेषां पाठ्यक्रमाणां भवन्तु, काव्यानां भवन्तु, रचनात्मक प्रवृत्तिः या वर्तते सर्वेषां विषयाणां यदा परिकल्पना क्रियते तदा टार्गेट ऑडियन्स इति कश्चन विषयः अत्र उल्लिख्यते। यानि काव्यानि अस्माभिः रच्यन्ते, ये विषयाः अस्माभिः उल्लिख्यन्ते, ये पाठ्यक्रमाः अस्माभिः निर्मीयन्ते, तेषां पठनार्थं के भवन्ति तत्र योग्याः, केषां कृते एते विषयाः अस्माभिः लेखनीयाः इति विचिन्त्य एव अस्माभिः काव्यानि लेखनीयानि भवन्ति। कदाचित् तत्र तत्र पाठकाः दर्शकाः अस्माभिः ज्ञातव्याः, ते दर्शकाः कथं भवन्ति इति ज्ञात्वा एव अस्माकं काव्यरचना प्रवृत्तिः स्यात् इति अत्र अस्माभिः ज्ञातव्यम्। तत्र टार्गेट ऑडियन्स विषये यदा चिन्त्यते, काव्यरचना प्रवृत्तिः कथं भवति इति यदा टार्गेट ऑडियन्स विषये अस्माभिः चिन्त्यते, तदा केचन अंशाः अत्र उल्लेखनीयाः भवन्ति। यत् पाठ्यपुस्तक लेखन संदर्भे कदाचित् माने काव्यरचना लेखन संदर्भे किं वक्तव्य उच्यते, लेखकाः अलौकिकाः भवन्ति। ते कस्यापि काव्यस्य अस्तित्वं सम्पादयितुं, काव्यस्य रचनायै, रचना प्रवृत्त्यर्थं, रचना सम्पादनार्थं अनेकं किमपि कुर्वन्ति। अहोरात्रं तस्य
तत्र स्वयं समयं नियोज्य बहु परिश्रमं कृत्वा विद्वान् एव विजानाति विद्वज्जन परिश्रमम् इति नहि वन्द्या विजानाति गुरुभ्यं प्रसववेदनम् इति उच्यते। यः काव्यं रचयति काव्यं लिखति तस्य वेदनां विद्वान् एव कश्चन ज्ञातुं शक्नोति। अहोरात्रं श्रमं कृत्वा यत्किमपि सम्पादयति अनेकं किमपि कृत्वा यत्किमपि सम्पादयति तत् पठति पाठकः। पाठकः अहोरात्रं तस्य उत्पादकैः साकं जीवति। तत्र ये पाठकाः भवन्ति सहृदयाः येषां विशदीभूते मनोमुकुरे वर्णनीय तन्मयी भवन योग्यता ते एव सहृदय संवादभाजः सहृदयाः भवन्ति। काव्यानुशीलनवशात् विशदीभूते मनोमुकुरे वर्णनीय तन्मयी भवन योग्यता भवति ते एव सहृदय संवादभाजः सहृदयाः भवन्ति। टार्गेट ऑडियंस तेषां कृते एव अस्माकं काव्यं भवति। ते अस्माकं काव्यानि पठित्वा अहोरात्रं तैः साकम् एव जीवन्ति। ते सर्वेपि पाठकाः सहृदयाः काव्यैः साकं जीवन्ति। तस्य लेखनं काव्यस्य लेखनं यत् क्रियते कवेः लेखनं यद् वर्तते केवलं कठिनशब्दानां स्पष्टवाक्यैः लेखनं न भवति। तत् केवलं शत्रुमित्रभावैः संघर्षार्थं न भवति। शब्दाडम्बरमेव केऽपि कवयः कुर्वन्ति न काव्ये निजे इति अत्र उच्यते। स्वार्थायैव परे स्तुवन्ति मनुजान् क्षोधीयसो नायकान् इति उच्यते। केचन स्वार्थपरवशाः तत्र राज्ञः स्तुतिं कुर्वन्ति। कदाचित् केचन शब्दाडम्बरम् इच्छन्ति। बहु अनुप्रासयुक्त शब्दानां योजनं कृत्वा काव्यानि रचयन्ति। तेषां प्रवृत्तिः तत्र तत्र भवति। तत्र गौडबन्धः पुनश्च ओजो गुणः तत्र अवलोक्यते। रीतिः अपि तत्र गौडी रीतिः पुनश्च ओजो व्यञ्जक वर्णाः तत्र प्राप्यन्ते। परन्तु तथा न भवति। वर्ण सौष्ठवं प्रदर्शयितुं कवेः काव्यं न भवति। कठिन शब्दानां उल्लेखनं कविता रचना प्रवृत्तेः मुख्यं प्रयोजनं न भवति। केवलं शत्रुमित्रभावैः संघर्षं कर्तुं तादृशानि काव्यानि न प्रवर्तन्ते। तत् केवलं प्रकाशन योग्यतायै मानदण्डानां परिपूर्णार्थं न भवति। न किमपि एकं काव्यं लिखामः अस्माकं API स्कोर मध्ये एकं काउंट भवति। अस्माकं कृते अंकाः प्राप्यन्ते। पुस्तकम् एकं किमपि भवतु तादृशं काव्यरूपेण भवतु इति विचिन्त्य तथा प्रकाशन योग्यतायै मानदण्डानां परिपूर्णार्थं सुन्दरं भवति। चित्राणि स्थापयामः अक्षराणि बृहत् किञ्चित् स्थापयामः पुटसंख्यां वर्धयिष्यामः इति एवं प्रकारेण विचिन्त्य पुस्तकस्य काव्यस्य रचना प्रवृत्तिः न भवेत्। प्रकाशन योग्यता संपादनार्थं ये मानदण्डाः भवन्ति तेषां मानदण्डानां परिपूरणार्थं काव्यरचना प्रवृत्तिः न भवति। कदाचित् एकमपि पद्यम् एकः श्लोकः सहृदय हृदयम् आवर्जयति। सहृदयाः तेन परिवर्तिताः जायन्ते। तेषां मानस परिवर्तनं भवति। तेषां जीवन परिवर्तनं भवति। तेषां जीविकायाः कृते उत्तम सोपानं प्राप्यते। न भवति तत्र केवलं मानदण्डानां प्रकाशन योग्यता संपादनार्थं मानदण्डानां परिपूरणार्थं न च प्रश्नकरण प्रक्रियायाः तीव्रवातैः अग्रेसारणं। तत्र अनेकान् प्रश्नान् संस्थाप्य केवलं काव्यानि लिखामः तदपि न भवति तत्र प्रयोजनं प्रवृत्तेः प्रयोजनं। तत् केवलं तादृशः भ्रमः न भवति यत् किम् अथवा कथं प्रकाशनीयम् इति। मया पुस्तकं लिखितं कथं मया पुस्तकं प्रकाशनीयं कुतः प्रकाशनीयं केन प्रकारेण प्रकाशनीयम् इति विचिन्त्य तत्र अस्माभिः काव्यानि न रचनीयानि। काव्यप्रवृत्तिः तदर्थं न भवेत्। अपि च तल्लेखनं तदर्थं न भवति यत् जनाः पाठकाः कथं तत् क्रेतुम् आकृष्टाः स्युः। जनाः तत्र क्रेतुं तत्र कथं तत्र आकृष्टाः भवेयुः तद् विचिन्त्य अस्माकं काव्यरचना प्रवृत्तिः न भवेत्। तत्र भवति किमर्थं तत्र काव्यरचना प्रवृत्तिः कथं भवेत्। एतत् लेखनम् अवधारणानां विचाराणां वा प्रकाशं तत्र स्वायत्तीकरोति। कवेः लेखनं कविता लेखन प्रवृत्तिः तत्र विचाराणां प्रकाशं करोति। अवधारणानां विचाराणां च प्रकाशं स्वायत्तीकरोति। तत्र कश्चन प्रकाशः जायते। कश्चन भावप्रकाशः भवति। अन्तर्वेदनायाः प्रकाशः भवति। अपि च तत् तान् वास्तवरूपं ददाति। एतत् स्वल्पाक्षरैः भवति कदाचित् स्वल्पवाक्यैः भवति चेदपि अभिज्ञतायाः एकं विश्वं सृजति। एतत् तादृशं किमपि तत्र जनम् अभिप्रदृणाति
बलात् आकर्षति येन साकं लेखकस्य कदापि साक्षात्कारः नास्ति। एतत् कदाचित् तादृशं किमपि वस्तु भवति, तादृशं जनम् आसन्दिकायाम् उपावेश्य पुनः पुण्येन पुटपरिवर्तनार्थं तत्र उदुज्जति, अर्थात् प्रेरयति, अभिप्रेरयति। तत्र कविता रचना प्रवृत्तिः तथा भवेत् येन कश्चन पाठकः, कश्चन सहृदयः कवितां दृष्ट्वा, कविता काव्यं पठित्वा एकस्याम् आसन्दिकायाम् उपविश्य अहोरात्रं कवितायाः, कविता ग्रन्थस्य पुटपरिवर्तनम् एव कुर्वन् भवतु इति भवेदिति। तादृशी भवति कविता रचना प्रवृत्तिः। कवितायां तादृशाः भावनाः, तादृशाः शब्दाः, प्रसाद गुणगुम्फित शब्दाः भवेयुः, येन सहृदयः एकवारं पुटपरिवर्तनं करोति चेत् तस्मिन्नेव पुटे तत् ग्रन्थम् आमूलात् अन्तं यावत् पठितुं प्रवृत्तः भवेत्। एतादृशी भवति कविता प्रवृत्तिः आधुनिक समाजे जनानां भवति। Writers are superhuman. They do a lot to bring a book into existence. Readers are always being with his products day and night. The writing is not just the writing of clear sentences. That's hard. It is not just battling with the Shatru Mitra, the enemy or friends. Resistance. It is not meeting publishability standards or striding forward into the howling winds of the coring process. It is not just the confusion of whether and how to publish or how to persuade people to buy your book. Ete sarve vishayaah न भवन्ति. It is catching a glimmer of an idea and turning it into a actual thing. It's creating an entire world of experience in about a few sentences. It's forcing someone you never met to sink into a chair and keep turning the page. एवं प्रकारेण भवति काव्यस्य रचना प्रवृत्तिः। यदि भवति एतादृशी प्रवृत्तिः तदा सर्वेपि तत्र प्रवृत्ताः पठनार्थं प्रवृत्ताः भवेयुः। एकवारं पठन्ति चेत् कदाचित् निवृत्ताः अपि न भवेयुः इति। एवं भवति कविता प्रवृत्तिः। आधुनिक समाजे कवितायाः प्रवृत्तिः तथा भवति। एकवारं पठामश्चेत् शिरोवेदना न भवेत् पुनः कविता पठनार्थम्, एवं तत्र अस्माभिः वक्तव्यम् अस्ति। अत्र लक्षितपाठकाः अत्र ज्ञातव्याः भवन्ति। तत्र कदाचित् कविता लेखन संदर्भे लक्षित पाठकानां परिचयः अस्माकं कृते ज्ञातव्यः। विशिष्टं किमपि एकं समूहं प्रति एतत् सूचयति, संकेतयति, यस्य लेखने रुचिः तेन लाभः इत्यादयः विषयाः अत्र चिन्त्यते। पाठकानां समस्याः, आवश्यकताः अत्र विशिष्टरूपेण चर्च्यन्ते। यदा भरतमुनिः नाट्यशास्त्रस्य रचनां कृतवान् तदा तस्य लक्षितपाठकाः, प्रेक्षकाः आदौ परिशीलिताः। नाट्यशास्त्रं भवन्तः पश्यन्तु, भवतां देवतानां च शुभाशुभ विकल्पकः कर्मभावान् मयापेक्षी नाट्यवेदो यन्मया कृतः नैकान्ततोऽत्र भवतां देवानां चानुभावनं त्रैलोक्यस्यास्य सर्वस्य नाट्यं भावानुकीर्तनं क्वचित् धर्मः, क्वचित् क्रीडा, क्वचित् अर्थः, क्वचित् समः, क्वचित् हास्यं, क्वचित् युद्धं, क्वचित् कामः, क्वचित् वधः, धर्मो धर्म प्रवृत्तानां, कामः कामोपसेविनां, निग्रहो दुर्विनीतानां, विनीतानां दमक्रिया, क्लिबानां धार्ष्ट्य जननम, उत्साहः सुरमानीनां, अबुधानां विबोधश्च, वैदुष्यं विदुषामपि। एवं प्रकारेण भवेत्। सर्वेषां कृते अस्माकं रचना प्रवृत्तिः, अस्माकं ये तत्र लक्ष्यपाठकाः भवन्ति तान् आधारीकृत्य एव अस्माकं प्रवृत्तिः भवेत्। न केवलं किमपि अस्माभिः लेखनीयं। धर्मो धर्म प्रवृत्तानां, कामः कामोपसेविनां, निग्रहः दुर्विनीतानां, विनीतानां दमक्रिया, क्लिबानां धार्ष्ट्य जननम, उत्साहः सुरमानिनां, अबुधानां विबोधश्च, वैदुष्यं विदुषामपि, ईश्वराणां विलासश्च, स्थैर्यं दुःखार्दितस्य च, अर्थोपजीविनाम् अर्थः, धृतिरुद्वेग चेतसां, नाना भावोपसम्पन्नं, नानावस्थान्तरात्मकं, लोकवृत्तानुकरणं, नाट्यम् एतत् मया कृतम्, उत्तमाधममध्यानां नराणां कर्म संश्रयम्। उत्तम जनाः भवन्ति, मध्यम जनाः भवन्ति समाजे, अधम जनाः भवन्ति समाजे, तेषां सर्वेषामपि उत्तम मध्यम अधम जनानां कृते अस्माकं काव्यरचना प्रवृत्तिः भवेत्। हितोपदेश जननम, धृति क्रीडा सुखादिकृत, एतत् रसेषु भावेषु सर्व
क्रम सर्व कर्म क्रियास्वथ सर्वोपदेश जननम नाट्यम लोके भविष्यति इति नाट्य शास्त्र रचनायाः एतानि प्रयोजनानि तेन उक्तानि। नाट्य शास्त्र रचना प्रवृत्तेः प्राक् आदौ एतत् सर्वं तेन उल्लिखितं यत् एतदर्थम् एव मम नाट्य रचना प्रवृत्तिः अस्ति इति। एवमेव कविता रचना प्रवृत्तिः अपि एतानि लक्ष्याणि आधारीकृत्य एव भवेत्। सर्वेषाम् आधुनिक युगस्य ये कवयः भवन्ति तेषां सर्वेषां दुःखार्ता तत्र प्रतिभा व्युत्पत्तिः प्रतिभा व्युत्पत्तिः अभ्यासः इति तत्र त्रिवेणी संगमः अत्र त्रिवेणी संगमः वस्तु नेता एवं च रसः इति। यदि एतेषु त्रिवेणी संगमेषु इदानीं महाकुम्भमेळा चलति, गंगा स्नानार्थं सर्वे गच्छन्ति। एतादृशेषु त्रिवेणी संगमेषु स्नानं कृत्वा यदा कविः काव्यं रचयितुं प्रवर्तते तदा तस्य काव्यं निश्चितरूपेण जयन्ति ते सुकृतिनः रससिद्धाः कवीश्वराः नास्ति येषां यशक्काये जरा मरणजं भयम् इति अत्र उच्यते। एवं प्रकारेण यदा यदा अस्माभिः काव्यानि लेखनीयानि भवन्ति तदा प्रवर्तनं काव्ये रचना प्रवृत्तिः भवति। एते विषयाः अस्माभिः ज्ञातव्याः। इदानीम् आधुनिकयुगे समयः बहु तीव्रवेगेन धावति, अनेके विषयाः वक्तव्यार्थं भवन्ति। अहं कानिचन उदाहरणानि एवं च आधुनिककाले कथं काव्यानि रच्यन्ते, कीदृशी प्रक्रिया का इदानीं दृश्यते। कदाचित् वेदकाले वैदिक छन्दांसि आसन्, गद्यमयी रचना, पद्यमयी रचना, संगीतमयी रचना आसीत्। कदाचित् पुनः सूत्रयुगे सूत्रमयी रचना जाता, पुराणयुगे स्मृतियुगे पुराणयुगे त श्लोकमयी रचना, लौकिक छन्दसाम् उपयोगं कृत्वा रचनाः प्रवृत्ताः, तत्रापि गद्यमयी रचना भवति। तत्रापि पुनः कथा रचना तत्र उच्यते। काव्यस्य भेद विषये यदा चिन्त्यते काव्यस्य अनेके भेदाः भवन्ति। दृश्य श्रव्यत्व भेदेन पुनः काव्यं द्विधा मतम् इति उच्यते। दृश्य काव्येषु तत्र रूपकाणि उपरूपकाणि भवन्ति। श्रव्य काव्यं पुनः कथा आख्यायिकादि, पद्यकाव्यं गद्यकाव्यम् इति द्विधा विभज्यते। तत्र रूपकेषु 10 रूपकाणि, नाटक प्रकरण भाणो व्यायोग समवकार डिम इह मृग अंक एतादृशानि काव्यानि इदानीमपि रच्यन्ते। तत्र प्रवृत्तिः इदानीमपि बहूनां कवीनां दृश्यते। तत्र उपरूपकाणि पुनः 18 प्रकारकाणि भवन्ति। नाटिका, त्रोटक, गोष्ठी, सट्टक, नाट्य रासक, प्रस्थान, उल्लाप्य, प्रेंकण, रासक, श्रीगदित इत्यादय, हल्लिस, बाणिका इति एवं प्रकारेण तत्र उपरूपकाणि 18 प्रकारकाणि भवन्ति। एवमेव तत्र श्रव्यकाव्यस्य भेदत्रयं भवति। यथा पद्यकाव्यं गद्यकाव्यम् इति। पद्यकाव्येऽपि भेदाः अनेके प्राप्यन्ते। तत्र खण्डकाव्यं, गीतिकाव्यं, महाकाव्यं खण्डकाव्यम् इति भेदद्वयं स्वीक्रियते सामान्य रूपेण। गद्यकाव्यस्य गद्यकाव्यस्य तत्र कथा आख्यायिका रूपेण भेदः अस्ति। एवमेव तत्र चम्पूरूपेण गद्यपद्यमयी रचना चम्पूः इति उच्यते। कदाचित् नाटकादिषु अपि गद्यपद्यमयी रचना भवति, परन्तु तत्र अभिनयस्य प्रासंगिकता भवति। अभिनयः तत्र 4 अभिनयाः तत्र भवन्ति। अत्र चम्पूकाव्येषु अभिनयः न भवति इति एतादृशः विचारः संस्कृतवाङ्मये वर्तते। तादृशेषु तत्र काव्य रचना क्षेत्रेष्वपि अनेके प्रवृत्ताः कवयः इदानीम् आधुनिककाले दृश्यन्ते। तत्र अस्माकं संस्कृत प्रतिभा इति साहित्य केन्द्र साहित्य अकादमी द्वारा एका पत्रिका प्रकाश्यते। तत्र विविध आलोकः वर्तते। यथा छन्दोमयी काव्यरचनालोकः, काव्यालोकः, छन्दोविहीन काव्यालोकः, पुनः तत्र कथालोकः, नाटक दृश्यालोकः एवमेव इति एवं प्रकारेण आलोकाः विविधाः तत्र दृश्यन्ते। तत्र प्रकाराः तत्र प्रवृत्तिः अपि जनानां ज्ञायते। तत्र जनाः प्रवृत्ताः भवन्ति। पुनः तत्र इतोपि तत्र कुलकं, शान्दानितकम् इत्यादि भेदाः अपि पद्यकाव्यस्य भवन्ति। छन्दोमयी काव्यानि यानि वर्तन्ते तत्र एकपद्यमयी रचना, पद्यद्वयमयी, कदाचित् पद्यद्वयमयी रचना, पद्यत्रयमयी रचना, पद्यचतुष्टयमयी रचना इति एवं प्रकारेण अपि श्लोका एकश्लोकम्
आधारीकृत्य श्लोकद्वयम् आधारीकृत्य श्लोकत्रयम् आधारीकृत्यापि केचन श्लोकाः कानिचन काव्यानि वर्तन्ते, अष्टककाव्यानि भवन्ति, पुनश्च शतककाव्यानि भवन्ति, तत् कदाचित् 12 इति नाम्ना काव्यानि प्राप्यन्ते, नक्षत्रमाला काव्यानि भवन्ति, अपि च तत्र तत्र इतोपि 46 इति 42 46 इति नाम्ना कदाचित् हनुमान 40 इति वर्तते, 46 इति कदाचित् जगन्नाथ 46 इति तत्र 46 पद्यानां काव्यमेकं तत्र रचितं केनचित् पण्डितेन, अस्माकम् उत्कलीय पण्डितेन, अस्माकम् उत्कलपीठेन तत् काव्यं प्रकाशितम् अस्ति। एवम् आधुनिक संस्कृत कवीनां काव्य रचना प्रवृत्तिः विविध प्रकारकतया दृश्यते। कदाचित् आधुनिक संस्कृत साहित्ये गलज्जलिका इति उच्यते गज्जल, कब्बाली इति उच्यते कब्बाली, लोकगीतानि यानि वर्तन्ते लोकगीतानि, उपन्यासाः रच्यन्ते, लघुकथाः रच्यन्ते, जीवनीम् आधारीकृत्य कथाः रच्यन्ते, आत्मकथाः अपि रच्यन्ते, यात्रा वृत्तान्तरूपेण अपि कथाः रच्यन्ते, हास्यकथारूपेण काश्चन कथाः रच्यन्ते। एवं तत्र तत्र रचना प्रवृत्तिः एतेषु क्षेत्रेष्वपि दृश्यते। भाषान्तरात् संस्कृतेन अनुदित गद्यपद्य रचनाधारा अपि अस्माभिः आकलयितुं शक्यते। कदाचित् भाषाः बहुविधाः भवन्ति अस्माकं राष्ट्रे, राष्ट्रात् बहिः च। तत्तत् देशीयैः तत्तत् भाषाभिः स्वसाहित्यं समृद्धं कुर्वन्तः देशस्य इतिहासं, संस्कृतिं, सभ्यतां, समाजं च समृद्धं कुर्वन्ति अस्माकं कवयः, रचयितारः। यस्मिन् देशे साहित्यं नास्ति सः देशः मृतः इव प्रतिभाति विदुषां विचारः अयं वर्तते। आङ्ग्लभाषा इदानीम् अन्ताराष्ट्रीय भाषात्वेन परिचिता अस्ति। तया भाषया रचितं साहित्यमपि सर्वत्र प्रसारितं वर्तते। अस्माकं पुण्यभूमौ भारतवर्षे भाषाणां वैविध्यं दृश्यते। हिंदी भारतस्य राष्ट्रभाषा अस्ति। तेलुगु, कन्नड, ओडिया, तमिल, मलयालम आदि भाषाणां वैशिष्ट्यमपि अत्र वर्तते। एतासु भाषासु रचितानां साहित्यानां कोशः अपि पूर्णतया वरीवर्ति। अस्यां स्थितौ सर्वेषां संस्कृतीनां आचार व्यवहाराणां पारस्परिक आदान प्रदानार्थं तत्तत् भाषासु विरचितानां साहित्यानां सकल जनबोधार्थं सर्वजनादृत सार्वकालिक सार्वभौमिक सार्वजनिक भाषायाः उपयोगं कृत्वा अनुवादः क्रियते। कदाचित् पद्यानुवादः भवति, कदाचित् गद्यानुवादः भवति। इदानीं बहूनां चलचित्रगीतानाम् अनुवादे निपुणाः भवन्ति अस्माकं रुरुकुमार महापात्र महोदयाः। बहूनि पद्यानि तैः रचितानि, तेषां कृते पुरस्कारः व्यासश्री पीठपक्षतः दातव्यः। यतः ते निरन्तरं तत्र एतादृश पद्यानाम् अनुवादं कुर्वन्तः एव वर्तन्ते। बहुत्र प्रकाशयन्ति पत्रिकासु अपि, बहु उत्सुकाः दृश्यन्ते। यद्यपि वयोवृद्धिः अस्ति तथापि ते तत्र अतीव तत्र उत्साहं प्रदर्शयन्तः तानि काव्यानि लिखन्ति, अनारततया लिखन्ति। अहं प्रशंसां कर्तुम् इच्छामि। चलचित्र संगीत क्षेत्रे ते यानि पद्यानि रचितवन्तः अतीव उत्कृष्टतर पद्यानि, अतीव सरल सावलील शैल्या तत्र संगीतज्ञानं माध्यमेन गानमपि कारयन्ति। पुनश्च अस्माकं तत्र अन्येपि तत्र भवन्ति, सम्बलपुर प्रान्तेपि वर्तन्ते, तेपि तत्र लिखन्ति, पद्यानि रचयन्ति। अन्येपि बहवः तथा काव्यानि अनुदितानि काव्यानि लिखन्ति, अनुवादः अत्र चलति। यदि पश्यामः इदानीं द्वयोः भाषयोः प्राधान्यं वैश्विकस्तरे दृश्यते, यथा आङ्ग्लभाषा एवं च दैवी वाक् भारतीय संस्कृत भाषा च। अत्र अस्ति खलु, चलति खलु, क्लेशः नास्ति। यद् वदन्ति अहं स्थिरः भवामि। एवं तत्र पराधीन भारते आङ्ग्लशासकेषु प्रसिद्धः सार् विलियम् जोन्स् महोदयः अभिज्ञानशाकुन्तलं नाम्नः कालिदासकृतस्य नाटकस्य अनुवादं कृत्वा विश्वस्तरे भारतीय संस्कृतेः प्रचारार्थं महान् प्रयासः तेन प्रदर्शितः। अनन्तरं जर्मनी देशीयेन फोस्टर नामधेयेन आङ्ग्लविदुषा तस्यैव नाटकस्य जर्मनी भाषया अनुवादः कृतः। एवं परवर्ती पर्याये श्रीमद्भगवद्गीता, उपनिषदः, पंचतन्त्रं, बृहत्कथा, मेघदूतं, गीताञ्जलिः इत्यादयः ग्रन्थाः अपि तत्र विद्वद्भिः अनूदिताः। एषा प्रवृत्तिः दृश्यते रचनाक्षेत्रे, काव्यरचनाक्षेत्रे इति मम अभिप्रायः। एतादृशीं अनुवाद परम्परा न केवलं संस्कृतात् भाषासु अपि तु इतर भाषाभ्यः संस्कृतेपि आकलयितुं शक्यते। आङ्ग्लभाषायां शेक्स्पियर नाटकानि लक्ष्मण शास्त्री तैलङ्गेन तत्र अनुदितानि वर्तन्ते।
वर्तन्ते। एवमेव तेलुगु कन्नड ओडिया प्रभृति भाषाभ्यः अपि अनुवादाः प्राप्यन्ते। ओडिया भाषातः संस्कृते कृतानुवादकेषु हरे कृष्ण सत्पथि महोदयाः धर्मपदमिति तत्र इत्यस्य अनुवादं कृतवन्तः। हरे कृष्ण मेहर महोदयाः तपस्विनी प्रणयवल्लरी मेघदूतम् अर्घ्यस्थाळी वर्षा गीतगोविन्दम् इत्यादीनाम् अनुवादं कृतवन्तः। गोपबन्धु मिश्र महोदयाः कनीयान् राजकुमारः इति अनूदित काव्यं लिखितवन्तः। भागीरथी नन्द महोदयाः याज्ञसेनी इति उपन्यासं लिखितवन्तः। उल्लङ्घनं भारतवर्षं सृष्टितत्त्वानुचिन्तनम् इत्यादीनां काव्यानां तत्र अनूदित काव्यानां रचयितारः भवन्ति भागीरथी नन्द महोदयाः। नारायणदास महोदयाः अपि बाजीराउतं बेदुइन गीतं सृष्टिः वात्यासारः सप्तपदी इति काव्यानां रचनां कृत्वा नवप्रवृत्तिं प्रदर्शितवन्तः। एवम् अस्याम् अनुवादधारायां नैकानि महाकाव्यानि अनुदितानि खण्डकाव्य कथाख्यायिका काव्यानि उपन्यासाश्च अनुदिताः वर्तन्ते। अत्र उदाहरणार्थम् आधुनिक पद्य कदम्बस्य कथं संस्कृतानुवादः कविभिः क्रियते तत् किञ्चित् अत्र उपस्थापयितुम् इच्छामि। काळात् निद्र पोनिब्बनु इति तेलुगु मूल काव्यस्य GSR कृष्णमूर्ति महोदयैः कालं न निद्रापयाणि इति नाम्ना अनुदितः ग्रन्थः साहित्य अकादम्याः 2014 तमे संवत्सरे प्रकाशितः। अत्र अनुवादधारा पश्यतु। कालपत्रे कालातिथिम् असह्या कालातिथिम् अस्या लिखामि मस्याः कालातिथि मस्या लिखामि मस्याः नाम अश्रुजलम् धूमज्योतिः सलिलमरुतां सन्निपातोऽपि मेघो मेघ एव विज्ञाने बहुवास्तवा विस्कारके केवलं एव तत् कवित्वम् अजायत आघातस्य पक्षिणः आकाशः इतोऽप्यनन्तं भवति पक्षी किं तूष्णीं तिष्ठति वा तस्यान्तं द्रष्टुं पक्षान् प्रसारयति इति एवं प्रकारेण अनुवादः अस्माभिः आकल्यते। एवं आधुनिक काव्यधाराश्रितानां काव्यानाम् अनुवादक्रमे कालीपद तर्काचार्यस्य गान्धार्यावेदनं जगन्नाथ पाठकस्य असदुल्लास खां गालिब कृत गालिब काव्यस्य अनुवादः वाणीरत्न पंडित गदाधर दासस्य चंद्रभागा HB चकेरूर महोदयस्य गिर्बाण गीतांजलिः क्षीरोदचंद्रदासस्य चिलिका इत्यादयः अपि प्रसिद्धाः ग्रन्थाः प्रसिद्ध काव्यप्रवृत्तिः अत्र आकल्यते। एवं अत्र इतोपि नवाचारः कश्चन दृश्यते प्रवृत्तौ। प्रान्तीय भाषायां छन्दोभिः कविता रचनाधारा। प्रान्तीय भाषायाम् अस्माकं यानि छन्दांसि वर्तन्ते या रचनाधारा अस्ति तया रचनाधारया तैः छन्दोभिः अपि पद्यानि रच्यन्ते। आधुनिक कविता रचनाधारायां प्रान्तीय छन्दोभिः कवितानां कापि अपूर्वा धारा अत्र प्राप्यते। भारतात् बहिः वा साहित्यिकैः तत्तत् प्रान्तेषु प्रचलितानां छन्दसां प्रयोगं कृत्वा तत्तत् भाषाभिः काव्यानि रचयन्तः दृश्यन्ते। किन्तु संस्कृत भाषायां कापि अपूर्वेयं धारा प्राप्यते यत्र भाषान्तरेषु प्रान्तभेदेन प्रयुक्तानां छन्दसाम् उपयोगं कृत्वा कविभिः काव्यानि रच्यन्ते। संगीत शास्त्रदृष्ट्या रागतालाश्रित कविता रचनाधारा लोकगीतानुकृतिमूला कविता रचनाधारा छन्दोविहीन काव्य रचनाधारा वैदेशिक धाराश्रित संस्कृत हाइक्यू सिजो प्रवृत्तयः भवन्ति रचनायां तत्र दृश्यन्ते। एवं वैदेशिक धाराश्रित संस्कृत कविता रचनाधारा संस्कृतेतर भाषा संयोजन पूर्वक काव्य रचनाधारा। माने यदा संस्कृत काव्यं लिखन्ति तत्र काव्येषु संस्कृतेतर शब्दानां संयोजनं कृत्वा अपि काव्यानि रचयन्ति। तत्र कबीर महोदयानां दोहावली भवन्तः पश्यन्तु। तत्र दोहावलीषु अपि संस्कृते माने भाषेतर तत्र भाषाणां प्रयोगः दृश्यते। यथा नींदक नियरे राखिए आंगन कुटी छबाय बिन पानी साबनु बिना निर्मल हाय सुभाय इति अस्मिन् पद्ये आंगन कुटी छबाय नींदक नियरे राखिए नियर इति शब्दः आंग्ल भाषायां वर्तते। नियरे इति तेन लिखितं नियरे समीपे इत्यर्थः। तत्र निन्दकजनः यः भवति समीपे तस्य कृते स्वप्राङ्गणे कुटीरं निर्माय स्थापयन्तु तेन भवतां स्वभावः निर्मलः भविष्यति। माने तत्र फेनकं विना स्वभावः निर्मलः भविष्यति। तत्र
जलं विना स्वभावः स्नानं विना स्वभावः निर्मलः भविष्यति। यदि निन्दकः व्यक्तिः समीपे नियरे तत्र स्थाप्यते इति नियरे शब्दस्य प्रयोगं कृत्वा तत्र कथं तत्सः लिखितवान्। एवमेव अन्यानि पद्यानि भवन्ति। हिन्दीभाषायाः प्रयोगः दृश्यते संस्कृतकाव्येषु, एवमेव आङ्ग्लभाषायाः प्रयोगः दृश्यते, उडिया भाषायाः प्रयोगः दृश्यते। मया एकः श्लोकः रचितः कथं तत्र हिन्दी इंग्लिश भाषायाः आङ्ग्लभाषायाः तत्र प्रयोगः अस्ति। यस्याः प्रेम विना सखे भवति तत् संडे वासरे स्वापदाम्, संडे वासरेषु आपदां वासरः भवति। कथं भवति इत्युक्ते स्याड् डे भवति। स्याड् डे इति उच्यते। स्याड् डे तत् कथयामि किन्नु भवतः मण्डेऽत्र मोण्डे तथा MONDAY मोण्डे इति उच्यते। मोण्डे भवति। एवं प्रकारेण ट्यूस्डे तद् हृदि घातयन् प्रतिफलं टीयर्स डे जायते। मम कवितायां टीयर्स डे इति माने अश्रुमय दिनं भवति। तत् यदि समीपे नास्ति सा प्रियतमा, ट्यूस्डे भवति टीयर्स डे। स्याड् डे तत् कथयामि किन्नु भवतः मण्डेऽत्र मोण्डे तथा ट्यूस्डे तद् हृदि घातयन् प्रतिफलं टीयर्स डे जायते। वेड्नेस्डे यद् वर्तते, वेड्नेस्डे सहि वेस्ट डे भवति तत् मम कृते। वेड्नेस्डे सहि वेस्ट डे तथा थर्सडे किं भवति थर्स्टी डे आकल्प्यते। थर्स्टी डे इति उच्यते। माने किं भवति तृष्णायाः दिवसः भवति, थर्स्टी डे आकल्प्यते। फ्रैडे फक्कति तिक्तफेरबरबं फ्रैडे फक्कति। फ्रेट डे समं FRIEGHT फ्रेट डे भवति। फ्रेट डे समं फ्रैडे फक्कति इति अत्र उच्यते जीवने। पुनश्च सैटरडे खलु तत् सदा सटरडे यद् वर्तते तत् सैटरडे SHATERDAY इति सैटरडे भवति। सैटरडे खलु तत् सदा सटरडे संक्षोभ्य हृतसागरं संक्षोभ्य सैटरडे भवति इति अत्र उच्यते। इत्थं भास्कर चंद्र भौम सनयः सौम्यांगिरस भार्गवाः यस्याः त्याग फलेन तेन सुखदाः सा मे मनः प्रेयसी तथा भवति। एते दिवसाः यस्याः माने वियोगेन कदाचित् मम मनः खेदं प्राप्नोति। माने यस्याः त्याग फलेन ते सर्वेपि दिवसाः न सुखदाः सा मे मनः प्रेयसी इति अत्र भाषान्तरस्य प्रयोगः मम काव्ये अत्र मया कृतः। न केवलं मम काव्ये, अन्येषां काव्येष्वपि एतादृशः प्रयोगः दृश्यते। एतादृशी भवति नवप्रवृत्तिः काव्यरचना धारायां। भाषान्तरेषु प्रचलितानां चलच्चित्राणां संगीतानि आश्रित्य काव्यरचना धारा दृश्यते। कदाचित् मम मातुलाः आसन्। बाहारो फूल बरसाओ इति गीतम् आधारीकृत्य स्वयमेव उडिया भाषया काव्यं रचितवन्तः। एवमेव तत्र अनुवादः न भवति, परन्तु संगीतशैली यथा वर्तते तद्वदेव अस्माभिः तया शैल्या एव काव्यानि लिख्यन्ते गायन्ते च। अस्माकं कालीप्रसन्न शतपथी महोदयाः एतादृशानि बहूनि काव्यानि लिखितवन्तः। उर्दू भाषया प्रचलित गज्जल इत्यस्य अनुकृतिपूर्वक काव्यरचनाधारा गज्जलानाम् गलज्जलिकानाम् अनुवादः अपि भवति। कदाचित् नवीन प्रवृत्तिः नव रचनाः अपि गलज्जलिका शैल्या तत्र क्रियन्ते। एवं विषयवस्तु दृष्ट्या समाजे नवजागरणाय प्रवृत्ता काव्यरचनाधारा इदानीं दृश्यन्ते। एवं यत्र प्राचीन परंपरायां महाकाव्य, खंडकाव्य, कोशकाव्य, विरुद्धकाव्य, करंभक, कथा, आख्यायिका, चंपू, रूपक, उपरूपक प्रवृत्तीनि काव्यानि रचितानि तत्र दूतकाव्य, संदेशकाव्य, अन्यापदेशकाव्य, लहरीकाव्य, विमानकाव्य, तत्र व्योमयान शतकम् इति विमानकाव्यं लिखितम्। एकांकिका, कथानिका, लघुकथा, दीर्घकथा, उपन्यासादि नवीन युगस्य काव्यानि नवीन परंपरायां स्थानं प्राप्नुवन्ति। डॉक्टर नारायण दास महोदयाः संस्कृत साहित्ये पश्चिमबंगस्य अवदानम् इत्याख्ये ग्रन्थे आधुनिक संस्कृत साहित्यस्य वैशिष्ट्योल्लेखन संदर्भे विविधानां समीक्षकाणां मतानि प्रस्तुवन्ति। तेषु रहसबिहारी द्विवेदी महोदयाः वदन्ति आधुनिक रचना प्रवृत्तिः कथं भवति इति। रहसबिहारी द्विवेदी महोदयाः वदन्ति वस्तुतः सर्गसंख्यायाः पद्यसंख्यायाः वा परिशोभन परिसीमनं लक्षणे न युक्तम्। हम कुछ सर्ग बना देंगे, 10 सर्ग में अपना काव्य लिख देंगे, 5 सर्ग में अपना काव्य लिख देंगे, ऐसा नहीं है। तत्र सर्ग संख्यायाः पद्य संख्यायाः वा
परिसीमनं लक्षणे तत्र न आगच्छति। महाकाव्यं प्रतिपाद्य विषयानुरोधेन कवि धिया प्रस्तुतीकृतं सानुपातिकं नियमम् एव अत्र स्वीकार्यं स्यात्। ज्ञान विज्ञानस्य अस्मिन् नवीनालोके वस्तुनः जीर्ण परंपरा तिरोहिता एव दृश्यते। अधिकांशतः कथा द्रव्यं तथा न स्वीकृतं तथा प्राचीन महाकाव्येषु आवश्यकम् इव प्रतीयते। तत्र आधुनिक काव्येषु यथा आवश्यकता भवति तद्वत् अस्माभिः कथावस्तु न स्वीक्रियते। कथावस्तु यत्किमपि कथावस्तु स्वीकृत्य सर्गश्लोक संख्यां वर्धयित्वा पुटसंख्यां वर्धयित्वा सर्गसंख्यां वर्धयित्वा अस्माभिः काव्यानि लिख्यन्ते, परन्तु तत् काव्यं कदाचित् समयोपयोगी न भवति। वस्तुतः काव्यं सर्वदा समयोपयोगी भवत्येव। किञ्चित् तत्र किञ्चित् परिमाणेन भवति, कुत्रचित् पूर्ण परिमाणेन भवति। तदा तदा समय परिवर्तनेन काव्यानां स्वरूपे परिवर्तनं दृश्यते। यथा मया उक्तं, यदा स्वाधीनता संग्रामः जातः तस्मिन् समये संग्राम परक श्लोकाः रचिताः, कदाचित् भक्ति परंपरा प्रारब्धा, भक्तिमूलक रचनाः प्रारब्धाः। एवं प्रकारेण कदाचित् शृंगारस्य प्रारंभ, शृंगार युगस्य प्रारंभ कृष्णः आसीत्, राधिका आसीत्, तस्मिन् समये कृष्ण केळिम् आधारीकृत्य नाना रचनाः शृंगार परकाः जाताः। गीतगोविन्दं तेषु अन्यतमं भवति। एवं गीतगोविन्दम् आधारीकृत्य राम सीतयोः केळिम् आधारीकृत्य रचनाः जाताः। पार्वती शिवयोः केळिम् आधारीकृत्य कैलासरासम् आधारीकृत्य रचनाः जाताः। एवं तदा तदा काव्यानि रच्यन्ते परम्पराक्रमेण। एवं मंजुलता शर्मा महोदयायाः आविष्कारः आधुनिक पद्यधारायाम् एवं प्रदर्शितः। यथा साम्यवादः भवेत्, वास्तववादः भवेत्, अस्तित्ववादः भवेत्, राष्ट्रवादः भवेत्, रहस्यवादः भवेत्, विदेशजवादः भवेत्, स्वच्छन्दतावादः भवेत्, मनोविश्लेषणवादः भवेत्, अभिव्यञ्जनावादः भवेत्, प्रभाववादः भवेत्, धनवादः भवेत्, प्रयोगवादः भवेत्, प्रगतिवादः भवेत्, आकारवादः भवेत्, नारीवादः भवेत्, शाश्वतवादः भवेत्, जनवादः भवेत् इति एवं वादाः बहवः तत्र प्रदर्शिताः। तैः वादैः आधुनिक रचना प्रवृत्तिः भवेत् इति तैः तत्र लिखितं। श्रीमती निर्मलोपाध्यायस्य आधुनिकता लक्षणम् उद्धृत्य यथा आधुनिकतायां प्रदर्शितं शृंगारिक भावनायाः ह्रासः, राष्ट्रीय भावनायाः प्राबल्यम्। आधुनिक रचनाधारासु कदाचित् शृंगारस्य न्यूनता दृश्यते, पुनश्च राष्ट्रभावनायाः अधिक आधिक्यं दृश्यते। शृंगारं त्यक्तवन्तः जनाः। कदाचित् भक्तिभावस्य प्रादुर्भावः दृश्यते। बुद्धेश्वर षडङ्गी महोदयाः भक्तकवयः भवन्ति। सर्वदा किमपि स्तोत्रं विलिख्य प्रेषयन्ति। तत्र संस्कृतेः मूल्यबोधान् विलिख्य प्रेषयन्ति। नैतिक मूल्यबोधान् आधारीकृत्य तेषां रचना प्रवृत्तिः इदानीम् अवलोक्यते। अस्माकं तत्र उत्कलराज्ये अन्येपि सन्ति, तेषां नाम भवति तत्र तेपि तादृशाः कवयः ब्रजकिशोर महोदयाः, उत्कल यूनिवर्सिटी मध्ये ब्रजकिशोर महोदयाः भवन्ति, पुनश्च तत्र बरहमपुर मध्येपि ब्रजकिशोर महोदयाः भवन्ति। तेषां प्रवृत्तिः भिन्नतया दृश्यते। तेपि आधुनिक सामाजिक विषयान् स्वीकृत्य काव्यानि लिखन्ति। समग्र देशाय ऐक्यस्य सन्देशः इदानीम् अस्माकं काव्येषु प्राप्यते। समकालीन घटना प्रसंग वृत्तान्त निरूपणे जागरूकता दृश्यते। अस्माकं गुरवः आचार्याः हरे कृष्ण शतपथी महोदयाः देशभक्ति परक काव्यानि रचितवन्तः। तत्र भारतायनं, विश्वायनम्, इदानीं तेषाम् अन्यत् महाकाव्यं चलति अमृतायनम् इति। विश्वायनं, भारतायनं काव्यं यदि वयं पश्यामः तत्र अधिकाधिकतया तत्र भक्तेः, शान्तेः, मैत्र्याः, देशात्मबोधस्य, नैतिकमूल्यानां तत्र उपस्थापना कृता वर्तते। आधुनिक समाजस्य कृते यत्किमपि अपेक्षते भारतीय प्रतिबिम्बः तत्र दृश्यते, विश्वस्य प्रतिबिम्बः तत्र आकल्यते। तेपि तत्र हिमालयात् प्रारभ्य कन्याकुमारी यावत् सर्वेषामपि प्रान्तानां प्रदेशानां तत्र संस्कृतिः, सभ्यता कथमस्ति सर्वेषाम् उल्लेखनं कृतवन्तः। एतादृशी प्रवृत्तिः तेषाम् अस्ति। भारतायन नाम्ना अन्यदपि एकं महाकाव्यं वर्तते, तत्रापि प्रवृत्तिः तथा। कदाचित् चरित्रपरकाणि काव्यानि अपि भवन्ति। एवं राधावल्लभ त्रिपाठी महोदयानां मतानुसारेण आधुनिक साहित्यस्य विचारिताः गुणाः के भवेयुः इति ते वदन्ति। परंपरया सह आधुनिकतायाः समन्वयः करणीयः। आधुनिक काव्यरचना धारा या वर्तते एवं किमपि स्वेच्छया न लेखनीया, परंपरा या
आसीत् प्राचीन परंपरा तया प्राचीन परंपरया साकम् आधुनिक परंपरायाः समन्वयं कृत्वा अस्माभिः काव्यानि रचनीयानि। तत्र तत्र समाज संस्कारः प्रदर्शनीयः। समाजे ये संस्काराः अपेक्षन्ते तद्वदेव अस्माभिः काव्येषु विषयाः उपस्थापनीयाः। नूतन शब्द निर्माणं शब्द निर्माणे अस्माकं प्रवृत्तिः भवेत्। प्राचीन शब्दाः तु सन्ति, तेषाम् आधारेण काव्यानि लिख्यन्ते, परन्तु नवशब्द सर्जना अस्माकं कृते अपेक्षते। राष्ट्रवादिनी काव्यधारा भवेत्, पौरस्त्य ज्ञानं भवेत्, स्तुति काव्यानि भवेयुः। एवमेव देशभक्ति काव्यानि, व्यक्तिवादस्य उदयः, व्यङ्ग्य विभावनं, नवचैतन्यं, नव्य विषयाः, समकालिक कथा एवं नूतना विधाः इत्युक्ते हाइक्यू प्रवृत्ति विधानामपि प्रयोगः अस्माभिः करणीयः, अनुवादः करणीयः। एवमेव यथार्थबोधः भवेत्। कदाचित् अरस्तु बहवः विषयाः सन्ति अस्मिन् सन्दर्भे, नवाचार सन्दर्भे। यदा अरस्तु महोदयाः किं लिखन्ति कवीनां विषये, काव्यानि कानि भवेयुः? काव्यानि कदाचित् कस्यापि चरित्रम् अस्माभिः उल्लिख्यते, कदाचित् प्रतापरुद्रीयमिति प्रतापरुद्रदेवस्य विषये अलङ्कारग्रन्थः रचितः, कदाचित् गान्धीचरितं मया रचितं, तत्र कदाचित् नरेन्द्रारोहणमिति नरेन्द्रमोदिनः चरित्राणि अस्माभिः लिख्यन्ते, परन्तु तत्र अरस्तु महोदयाः विरोधं कुर्वन्ति। अस्मिन् सन्दर्भे अस्माभिः अंधतया कस्यापि चरित्रम् एवं तत्र न उपस्थापनीयम्। यतः यस्य विषये अस्माभिः लिख्यते, इदानीं पश्यन्तु, तत्र बहूनि चलच्चित्राणि निर्मीयन्ते, तत्र चलच्चित्रेषु चरित्रस्य उपस्थापना, नायक, वस्तु, नेता, रसः इति उच्यते। नेतॄणाम् उपस्थापना कथं क्रियते? नेतॄणां तथा उपस्थापना क्रियते येन समाजः भ्रष्टः भवति, समाजे शृङ्खला नास्ति। तत्र यतः नेतुः अन्वेषणम् अन्ये सहृदयाः कुर्वन्ति, काव्यानि कविभिः रच्यन्ते, अतीव सुन्दर सावलील पद्यावलिभिः काव्यानि रच्यन्ते। किमर्थं? बिकॉज फॉर द इमोशनल ब्लैकमेल टू द रीडर्स। ये पाठकाः भवन्ति तेषां मानसिक दृष्ट्या तेषाम् आकर्षणं कर्तुम् इमोशनली ब्लैकमेल क्रियते अस्माभिः तेषां कृते। अर्थात् किमपि तादृशम् असत्यं, तादृशं किमपि अतथ्यं, तादृशं किमपि अवर्णनीयः वस्तु, तादृशः कोऽपि अवर्णनीयः वस्तु तथा वर्ण्यते येन सहृदयाः आकृष्टाः भवन्ति। इदानीं तत्र गजनी चलच्चित्रम् आगतं, तत्र नायकस्य एवं प्रकारेण कर्तनं, सर्वे तथा कर्तनं कृत्वा युवानः भ्रमितवन्तः। कदाचित् इदानीं तत्र फिल्म् आगतं, तत्र किं तत्र वने तत्र दस्यु कार्यं करोति, तत्र तादृशं चलच्चित्रम् आगतं, सः हीरो तथैव अस्ति नाम सर्वेषाम् इच्छा भवति अहमपि हीरो भवितुम् इच्छामि। रामचन्द्रस्य चरित्रं वाल्मीकिना रचितं, यदा रचितं तेन बहु चिन्तितं, कोन्मस्मिन् साम्प्रतं लोके किम्बा इति। यदा नारदः तस्य आश्रमं प्रति आगतवान्, सः पृष्टवान् किं चरित्रम् आधारीकृत्य मया काव्यं लेखनीयं भवति, चरित्रस्य कस्य उपस्थापना मया क्रियते येन सर्वे जनाः तेन उपकृताः भवेयुः इति सः चिन्तितः एव आसन्। रामायणस्य आरम्भिकश्लोकान् पश्यन्तु, तत्र प्रायशः 20 श्लोकाः वर्तन्ते। जिज्ञासां करोति प्रवृत्तेः प्राक्, रचना प्रवृत्तेः प्राक् सः जिज्ञासां करोति कीदृशस्य नायकस्य उपस्थापना मया काव्यरूपेण क्रियते। इदानीं ज्ञानं प्राप्तं मया, बहूनि शास्त्राणि अधीतानि, परन्तु कथं कीदृशं काव्यं मया रचनीयम् इति यदा चिन्तितं तेन, नारदः तदा आगतवान्। नारदस्य कृते सः प्रश्नान् पृच्छति, सः एवं प्रकारेण पृच्छति यत् कीदृशं काव्यं मया लेखनीयं भवति इति। सः वदति कदाचित् श्लोकान् अत्र उपस्थापयितुम् इच्छामि। पश्यतु कथं सः नारदस्य कृते पृच्छति। प्रवृत्तेः प्राक् चरित्रोपस्थापना यदा अस्माभिः क्रियते, तत्र कोन्मस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यमान्, धर्मज्ञश्च कृतज्ञश्च, सत्यवाक् यो दृढव्रतः, चारित्र्येण च को युक्तः, सर्वभूतेषु को हितः, विद्वान् कः, कः समर्थश्च, कश्चैक प्रियदर्शनः, कः एक प्रियदर्शनः, आत्मावान् कः, जितक्रोधः, द्युतिमान्
कह अनसूयकः कस्य बिभ्यति देवाश्च, देवता भी किससे भय करते हैं। और जात रोषश्च संयुगे एतत् इच्छाम्यहं श्रोतुं परम कौतूहलं हि मे महर्षे त्वं समर्थोसि ज्ञातुम् एवं विधं नरम्। नारदं प्रति अयं वाल्मीकिः पृच्छति तद्विषये अहं किञ्चित् लेखितुम् इच्छामि। नारदः तदनन्तरं वदति बहवो दुर्लभाश्चैव ये त्वया कीर्तिताः गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैः युक्तः श्रूयतां नरः। इक्ष्वाकु वंश प्रभवो राम नाम जनैश्रुतः नियतात्मा महावीर्यो द्युतिमान् यस् बसि बुद्धिमान् इति नीतिमान् वाग्मी इत्यादि रूपेण बहवः श्लोकाः तेन प्रतिपादिताः। तत्र कदाचित् सर्वप्राचीन पाश्चात्य सौंदर्य शास्त्रविदा यूनान दार्शनिकेन प्लेटो महोदयेन उच्यते इट वुड बी रॉन्ग टू ऑनर ए मैन एट द एक्सपेंस ऑफ ट्रूथ। रिपब्लिक मध्ये तेन लिखितं सत्योपासकेन प्लेटो महोदयेन प्रदत्तमिदं मन्तव्यं सम्भवतः होमेरो महोदयानां रचनायाः निन्दां कृत्वा प्रदत्तम् इति प्रवदन्ति विज्ञाः। चतुर्भ्याम् अंधो भवति चक्षुर्भ्याम् अंधः होमेरो नामक कश्चन यूनानी कविः आसीत्। तेन इलियड ओडिसी इति महाकाव्यद्वयं रचितं। तत्र इलियड महाकाव्ये राज्ञः ट्रयवर्यस्य विजयः तेन प्रतिपादितः, ध्वंसः प्रतिपादितः। यूनानी वीरस्य एकलीसस् महोदयस्य वीरता तत्र वर्णिता अस्ति। एवमेव ओडिसी इति काव्ये यूनानी वीरस्य यूलिसस् कथा प्राप्यते। यथा भारतदेशे वाल्मीकि रचिते रामायणे लंका विजयस्य कथा अस्माभिः श्रूयते, सहृदय समाजम् आनन्दयति। तथैव ओडिसी इति काव्ये यूलिससस्य कथायाः आनन्दः प्राप्यते। प्लेटो महानुभावः तात्कालिक युगस्य होमोर विषये एतादृशाय मन्तव्याय कदाचित् युगपरिस्थितिः एव कारणमिति वदति। प्लेटो महोदयस्य समयः आसीत् ईसपूर्व 500 इति अत्र उच्यते। यूनानी जनान् आदर्श नागरिकान् कर्तुं तेषां मुख्यं लक्ष्यम् आसीत्। यथा तदा युवक युवतीनां भोगविलासस्य कृते शतपरामर्शः अपेक्षितः आसीत्। तात्कालिक कवितासु मनोरञ्जन साधनानि दृष्ट्वा ग्रीक जनानाम् अस्वस्थ मनोवेगं दूषितं राजनीतिक जीवनं नियन्त्रयितुम् एव प्लेटो महोदयः प्रयासं कृतवान्। तेन उच्यते वयं तस्याः आकर्षणं प्रति सचेतनशीलाः भवेम, किन्तु तेन सत्यं प्रताडयितुं न शक्नुमः। तत्र काव्यं कीदृशं भवति इत्युक्ते सत्याधारितं भवेत्, यत्र सत्यं भवति। वी आर वेरी कॉन्शियस ऑफ हर चार्म, बट वी कवितायाः चार्म यद् वर्तते, बट वी मे नॉट ऑन दैट अकाउंट बिट्रे द ट्रूथ। रिपब्लिक मध्ये अयं विषयः अस्ति। एतैः तादृशानां कवितानां विरोधः कृतः यत्र न्यायस्य सत्यस्य वा उल्लङ्घनं क्रियते, सत्यस्य सौन्दर्यस्य उत्तम उद्दिष्ट कर्मणां च विरोधः भवति। नो पोएट इज टू कंपोज एनी वर्सेस व्हिच ऑफेंड द व्यूज ऑफ लॉ एंड जस्टिस, ऑफ ब्यूटी एंड गुडनेस professed by the state, or to publish any composition until it has been seen and approved by the proper judges and guardians of the law। ये तत्र नीति नियम धारकाः भवन्ति। तन्मतेन सत्यं तदेव भवति येन व्यक्तेः समाजस्य च नैतिक आध्यात्मिक जीवनाय बलं प्राप्यते। तद् विपरीतं यद् भवति तद् असत्यम्। त्रासदी इति काव्य रचना संदर्भे उच्यते प्लेटो वर्येण यत् कविः भवति यशोभिलाषी, सः पाठकानाम् अंतर्वासनाम् उत्तेजयति, नाना वेगपूर्णांश्च करोति। अनेन असौ कविः पाठक समाजे लोकप्रियः जायते। सत्यम् उद्घाटयितुं कवेः आत्मा न प्रवर्तते। अत्र कविः केवलम् अनुकर्ता इति उच्यते। एतादृशानां कवीनां काव्येन सह ये संपर्कं स्थापयन्ति, प्रशंसन्ति, ते भवन्ति वञ्चिताः, प्रतारिताः, सम्मोहिताः एव इति नास्ति सन्देहः। यथा perhaps they may have come across imitation and been deceived by them. They have not remembered when they saw their works that these were thrice removed from the truth and could easily be made without any knowledge or the truth, because they are
appearance only and not realities इति एवं प्रकारेण अनेके विषयाः भवन्ति शब्दाडम्बरमेव केऽपि कवयः कुर्वन्ति काव्ये निजे स्वार्थायैव परे स्तुवन्ति मनुजान् क्षोधि यशो नायकान् शब्दार्थो भय संप्रयोगमपरे कल्या विधातुं कृति श्रीकृष्णाश्रित साधु काव्य रचने श्री विश्वनाथ कविः इति तत्र उच्यते विश्वनाथेन एवं प्रकारेण सन्ति काव्यानि तत्र एतादृशानि काव्यानि एव अस्माभिः रचनीयानि भवन्ति प्रयत्नेन धीराः समुद्रं तरन्ति प्रयत्नेन वीराः गिरिं लङ्घयन्ति प्रयत्नेन विज्ञाः पदं साधयन्ते प्रयत्नो विधेयः उद्यमेन हि सिद्ध्यन्ति कर्माणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः इति उच्यते कालिदासः वदति तितिर्षुः दुस्तरं मोहात् उडुपेनास्मि सागरं यदा रघुवंशं रचयितुं सः प्रवृत्तः तदा एतादृशस्य विषयस्य उपस्थापनं कथं करोमि महासागरः भवति अयं विषयः कथं तत्र अहम् अस्य सागरस्य उल्लङ्घनं कर्तुं शक्नोमि यदा सः नौका तत्र समुद्रतरणं कर्तुं प्रवर्तते महासागरस्य सन्तरणं कर्तुं प्रवर्तते कीदृशस्य रघुवंश सदृशस्य सागरस्य सः वदति तितिर्षुः दुस्तरं मोहात् उडुपेनास्मि सागरमिति उच्यते तथापि उद्यमेन हि सिद्ध्यन्ति तत्र कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मुगाः इति सुभाषितं काव्यज्ञ शिक्षयाभ्यासः इति मम्मटवचनं स्मारं प्रकृतं काव्यम् अस्माभिः लिख्यते तत्र तत्र अस्माकं प्रवृत्तिः भवति अतः उच्यते प्रवर्तेन धीराः समुद्रं तरन्ति प्रयत्नेन वीराः गिरिं लङ्घयन्ति प्रयत्नेन विज्ञाः पदं साधयन्ते प्रयत्नो विधेयः इति एवं प्रकारेण प्रयत्नः करणीयः नवकाव्य रचना प्रवृत्तिः सर्वेषां भवेत् यदा यदा काव्यानि लिखन्ति तदा किञ्चित् ज्ञात्वा एव लेखनीयं भवति अस्माकं पाठकाः के भवन्ति पाठकानां जीवनस्य उपरि जीविकायाः उपरि कथं मम काव्यस्य प्रभावः स्यात् मम काव्यं पठित्वा कदाचित् समाजः पथभ्रान्तः भविष्यति वा न वा इति एतत् सर्वं विचिन्त्य एव अस्माभिः काव्यं लेखनीयम् एवं प्रकारेण किमपि एकं मया लिखितं सरस्वत्याः प्रसादेन गुरोः कृपया दिवंगतयोः पित्रोः शुभ दिव्याशीर्वादेन तत्र किमपि श्रमं कृत्वा सामान्य श्रमं कृत्वा ग्रन्थान् काञ्चन दूरदर्शनपटे दत्ताढ्य वार्तावलिम् अन्तर्जालनिधिं विमृश्य कविता नौकाश्रितः अयं जनः श्रीमन्मोदि चरित्र चित्रण नदीं गंगोपमां दुस्तरां शक्तोभूत कृपया गुरोर्भगवतः पितृश्च सम्पारितुम् अत्र एवं प्रकारेण काव्यं मया लिखितं मम प्रवृत्तिः इदानीम् एतादृशी आसीत् यदा अहं काव्यं लेखितुं प्रवृत्तः तदा किञ्चित् रामायणस्य अध्ययनं कृतवान् तत्र वाल्मीकिः कथं रामचरित्रं लेखितुं प्रवृत्तः आसीत् कथं तस्य भाषा शैली आसीत् तत् सर्वं किञ्चित् मया परिशीलितम् एतादृशं चिन्तनम् आगतं तत्र एतादृशं काव्यं लेखितुं मम गुरवः अत्र तत्र मम गुरवः एव अत्र भवन्ति मार्गदर्शकाः मम आशीर्वादकाः एवं ज्येष्ठभ्रातरः बुद्धेश्वर षडङ्गी महोदयाः आचार्याः सत्यनारायण आचार्य महोदयाः अत्र अस्माकं विश्वविद्यालये सन्ति आचार्याः कंपेल सूर्यनारायण महोदयाः GSR कृष्णमूर्ति महोदयाः अन्ये राणी सदाशिवमूर्ति महोदयाः पुनश्च मम भ्रातरः सत्यनारायण दास महोदयाः सर्वेषां प्रेरणया अहं काव्यं किञ्चित् लिखितवान् तत्र सर्वेषाम् आशीर्वादः एव प्रधानभूतः भवति बुद्धेश्वर षडङ्गी महोदयानां कृते धन्यवादान् समर्पयामि अत्र मम कृते अवकाशं दत्तवन्तः अतः पुनः पुनः कृतज्ञताञ्जलिं विनिवेद्य बुद्धेश्वर षडङ्गी महोदयानां कृते प्रशांत कुमार मोहला महोदयानां कृते अत्र ये नारायण महोदयाः भवन्ति तत्र अन्ये उमाकान्त पण्डा महोदयाः भवन्ति ललितराणी महाभागाः मम गुरुकल्पाः मातरः भवन्ति तासां कृते अन्येषां सर्वेषां कृते शत्रूणां कृते अहं कृतज्ञताः विनिवेद्य विरमामि विस्तरात् धन्यवादाः। असाधारणम् उपस्थापनम् अत्र भवतां कृते किं वा अहं कथयामि अत्र मम वाणी न स्फुरति यथा भवन्तः अत्र विषयम् उपस्थापितवन्तः काव्य प्रवृत्ति धाराम् आधारीकृत्य अत्र यथा भवन्तः उपस्थापितवन्तः तत्र मन्ये
जे सर्वे अत्र संयोजिताः सन्ति अस्माकं शोधछात्राः मार्गनिर्देशकाः विद्वांसः मन्ये तेषां महान् उपकारः भविष्यति इति नास्ति अत्र सन्देहस्य लेशः। तत्र नवाचाराः कथम् इदानीम् अस्माकं समाजे प्रचलति तान् आचारान् आधारीकृत्य कथम् इदानीं कवयः कवितां रचयन्ति। तत्र वेदतः आरभ्य तत्र वेदस्य त्रयी इति कथनस्य तात्पर्यं तत्र गद्यपद्य गानमयीं धाराम् आधारीकृत्य वेदस्य रचना अभवत् इति हेतोः त्रयी नामकरणं कथम् अभवत् एतत् सर्वम् अर्थात् कविता रचनायाः या भवति पट्टभूमिः तत् सर्वं भवन्तः अत्र उपस्थापितवन्तः। अपि च तत्र उदाहरणेन भवन्तः अत्र सम्यक् प्रतिपादितवन्तः। तत्र कविता स्फुरणं कदा अस्मिन् विषये भवन्तः सम्यक् धारणाम् अत्र उपस्थापितवन्तः। मन्ये जे तावत् कविताम् इदानीं रचयितुम् इच्छन्ति तेषां कृते अयं महान् अवसरः। तत्र कविता स्फुरणं कदा भवति तत्र बहूनि कारणानि अत्र भवद्भिः उपस्थापितानि। पुनश्च अपरः एकः महान् विषयः तत्र टार्गेट ऑडियन्स केषां कृते वयं कवितां रचयामः, कवितायाः तत्र प्रभावः समाजस्य उपरि मानवानाम् उपरि कथं भवेत् अस्मिन् विषये यथा भवन्तः उपस्थापितवन्तः। अस्मिन् प्रसंगे राधामोहन गणनायक महोदयस्य अभिमतम् अत्र उपस्थापितवन्तः। पुनश्च अपराजिता वधू इति उपन्यासम् उल्लीकृत्य भवन्तः कथं विषयचयनं कर्तव्यम् अस्माभिः तत्र विषयवस्तु नायक नायिका पुनश्च रससंयोजनम् अस्मिन् विषये भवन्तः सम्यक् उपस्थापितवन्तः। तत्र सौन्दर्य सम्पादनं भवति कवेः प्रधानं कार्यम्। एतत् सर्वम् अत्र ये उपस्थिताः सन्ति मन्ये तेषां महान् लाभो भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। अस्तु अस्माकम् आमन्त्रणं स्वीकृत्य भवन्तः अत्र विषयम् उपस्थापितवन्तः इति हेतोः व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां प्रकटयामि। अस्तु तर्हि अद्य अस्माभिः सह ये सर्वे उपस्थिताः सन्ति तेषु अतनु आढ्य महोदय रायगंज विश्वविद्यालयतः, अतनु बंदोपाध्याय महोदयः, बलभद्र करण महोदयः, विवेकानंद सेठी महोदय, तत्र तिरुपतितः सी ललितालानी महोदय अस्माभिः सह संयोजिताः सन्ति। अत्र चंदन महांती, गंगाधर मेहर विश्वविद्यालयतः सुनील देई महोदयः, फरीदा मोल्ला, अपि च तत्र पाटलिपुत्रतः जी.एस. चौधरी महोदयः, इंद्रकृष्ण कुमार, अपि च नारायण नंबूदरी महोदयः केरलतः संयोजिताः सन्ति। प्रोफेसर पूर्णचंद्र उपाध्याय महोदयः अस्य कार्यक्रमस्य निर्देशकाः, उमाकान्त पंडा महोदयः अत्र संयोजिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। पुनश्च आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति अस्मिन् विषये यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् ते कृपया अत्र उपस्थापयन्तु। आचार्य। अस्तु आचार्य प्रशांत कुमार महोदय अपि धन्यवादं वितरामः। सोमनाथ महोदयस्य मुखारविन्दात् भवति श्रुतमेव। प्राचीनकाले कथं काव्यधारा आसीत्। प्लूटो महोदयानां लक्ष्यं किम्? प्लूटो महोदयानां यत् लक्ष्यम् अस्ति तत् लक्ष्यम् उल्लीकृत्य यदि वयम् अस्माकम् अर्वाचीन कवितानां समीक्षां करिष्यामः तर्हि मन्ये सर्वेषां कृते राजदण्डः स्यात्। यतोहि यावत् कालपर्यन्तं मानवानां मनसि सत्यस्य आविर्भावः न भवेत् तावत् कालपर्यन्तं समाजे मानवानां मानविकतायाः विकासः न स्यात् इति प्लूटो महोदयस्य एव आदर्शः। तदनन्तरं स्वयं गुरुवचनं खण्डितवन्तः एरिस्टटल महोदयः। प्लूटो महोदय दार्शनिकः, ह्यूमर् महोदयानाम् एव कवितां दृष्ट्वा ओडेसी इलियट इत्यादि दृष्ट्वा ते उक्तवन्तः नहि कवयः सदा सर्वदा मिथ्या वदन्ति। किमर्थम् इति कृते सत्यं तु किम् अस्ति? सत्यं सत्यस्य द्वितीय सत्यं भवति अस्माकं चिन्तनम् अस्माकं भावनं तत् चिन्तयित्वा पुनश्च कवि लिखति। अतः कवि तृतीय मिथ्या वदति इति तेषाम् आशयः।
किमर्थमिति कृते केवलमेव अस्माकम् आवेगस्य केवलं भावनायाः विकासः समाजस्य कृते न हितकारकः इति प्लेटो महोदयानां मतम्। किन्तु एरिस्टोटल् महोदयः स्पष्टतया उक्तवन्तः दुःखार्तानां श्रमार्तानां शोकार्तानां तपस्विनां विश्रान्ति जननं लोके नाट्यमेतत् भविष्यति। वयं जानीमः काव्ये मिथ्यात्वम् अस्ति, किन्तु तत्र यः आनन्दः प्राप्यते तत् आनंद प्राप्ति काले योगिनाम् आनंद प्राप्ति भवति। अतः काव्यं कवेः भावनाश्रितं भवेत्। तत् भारतीय परंपरायां पाश्चात्य परंपरायां तदर्थमेव काव्य रचना भवति। और सोमनाथ महोदयास्तु महान्तः कवयः ते अपि मोदी महोदयानां चरितं यत्तु काले काले यूनां सामाजिकानां उपकारकं स्यात् तत् आधारे कृत्य तैः एव सम्यक्तया काव्यरचना कृता। अन्येपि काव्यरचनं कुर्वन्ति। रचनायाः बहुविध धारा वर्तते। सर्वत्रैव अस्माकं दृष्टिभंगी यदि सम्यक् स्यात् तर्हि ततः अवश्यमेव कश्चन आनन्दः स्यात्। नहि बन्ध्या सरस्वती इति उच्यते तदर्थम्। कविः यत् पश्यति पाठकाः यदा तदेव पश्यन्ति तदा तु ते सहृदयाः भवन्ति। एतदर्थं येषां विशदीभूते मनोमुकुरे तन्मयी भवन योग्यता तैव सहृदय संवादभाजा इति उच्यते। अद्य नवीनतया एव नवीन तथ्यानाम् आविष्कारः जातः। अन्ये यथा प्रशान्त महला महोदयैः उक्तं यत् नवीनाः ये गवेषकाः सन्ति, प्राचीनाः अपि ये मार्गदर्शकाः सन्ति, तेषां सर्वेषाम् उपकारः स्यात्। कदाचित् काव्यकविताम् आधारे यदा गवेषणं भवति तदा तु अनेनैव प्रकारेण चिन्तनं मनसि अवश्यं भवेत्। तदनन्तरमेव काव्यस्य प्रकृतं तत्त्वं रहस्यं वा ज्ञातुं वयं पारयामः। बहु वक्तव्यं नास्ति। आगामिनि भानुवासरे पुनश्च वयं गमिष्यामः दर्शनतत्त्वं प्रति। बौद्धदर्शनस्य परिभाषाम् अनुसृत्य वयं तावत् श्रोष्यामः। अद्य समयः बहु जातः, अतः हम सब प्रार्थे अस्माकं पंडा महोदय शान्तिमन्त्रम् उपस्थापयन्तु। सर्वेभ्यः धन्यवादः। नमो नमः। नमो नमः आचार्य। नमो नमः। उमाकांत पंडा महोदय। हरि ओम देवो शांति, अंतरिक्षम शांति, पृथ्वी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्मा शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वे अनम्यूट कुर्वन्तु। विश्व कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः संस्कृतम जयतु भारतम जयतु संस्कृतम जयतु व्यासायनम जयतु